श्री गुरुभ्यो नमः। यदविद्याविलासेन भूतभौतिकसृष्टयः तन्नौमि परमात्मानं सच्चिदानन्दविग्रहम्। प्रामाण्यं स्वतोग्राह्यं परतो वा इति विचारावसरे प्रामाण्ये स्वतोग्राह्यत्वं नाम किम्, परतोग्राह्यत्वं नाम किम् इति निरूपितम्। ज्ञानग्राहकसामग्री तत्र तत्र आचार्याणां मतेषु भिद्यते इत्यपि निरूपितम्। तत्र मीमांसकानां मते तावत् ज्ञानं यया सामग्र्या गृह्यते तयैव सामग्र्या तन्निष्ठं प्रामाण्यमपि गृह्यते इति कृत्वा प्रामाण्यं स्वतो गृह्यते इति व्यवहारः। नैयायिकानां तु मते प्रामाण्यं परतोग्राह्यं, यया सामग्र्या ज्ञानं गृह्यते तया सामग्र्या प्रामाण्यं न गृह्यते, प्रामाण्यग्रहणार्थम् अन्या काचित् सामग्री अपेक्षिता। तथा च नैयायिकानां मते प्रामाण्यं ज्ञानग्राहकसामग्री भिन्नसामग्री ग्राह्यं, प्रामाण्यं स्वाश्रयविषयकग्रहजनकसामग्री भिन्नसामग्रीजन्यग्रहविषयः इति ह्यः अस्माभिः चिन्तितम्। इदमेकम् अवगच्छन्तु। यदि प्रामाण्यं ज्ञानग्राहकसामग्री ग्राह्यम् इति मीमांसकैः नैयायिकान् प्रति उच्यते, तर्हि नैयायिकाः सिद्धसाधनं वदन्ति। इत्युक्ते नैयायिकानां मते अपि प्रामाण्ये ज्ञानग्राहकसामग्री ग्राह्यत्वम् अस्ति। कथम् इति पश्यन्तु। अस्माभिः ह्यः नैयायिकानां प्रक्रिया दृष्टा किल। नैयायिकानां मते किं भवति? प्रथमतः घटेन्द्रियसन्निकर्षे सति अयं घटः इत्याकारकं व्यवसायात्मकं ज्ञानं जायते। पश्चात् घटमहं जानामि इति अनुव्यवसायो जायते। अनुव्यवसायेन व्यवसायात्मकं ज्ञानं विषयीक्रियते, किन्तु तन्निष्ठं प्रामाण्यं न विषयीक्रियते। तर्हि प्रामाण्यं कथं गृह्यते इत्यस्य उत्तरं किं वदन्ति तार्किकाः? अन्या काचित् सामग्री अपेक्षिता। सफलप्रवृत्तिजनकत्वलिङ्गकपरामर्शेण या अनुमितिः जायते तत्र प्रामाण्यं विषयः। सम्यक् अनुमानप्रयोगः कीदृशः? मम पूर्वोत्पन्नं ज्ञानं
प्रमा सफल प्रवृत्तिजनकत्वात् अनेन अनुमानेन प्रामाण्यं गृह्यते इति नैयायिकैरुक्तम्। किञ्चित् श्रद्धया शृण्वन्तु। अस्माभिः ह्यः कथं प्रतिपादितं? ज्ञानग्राहकसामग्री व्यवसायादिघटितसामग्री, ज्ञानग्राहकसामग्री भिन्नसामग्री परामर्शादिघटितसामग्री, तया सामग्र्या प्रामाण्यं गृह्यते इति उक्तं किल? तत् सत्यं, किन्तु एतावदेव उच्यते चेत् कश्चित् क्लेशः अस्ति। कः क्लेशः? यदा द्वयोर्जल्पकथा चलति, मीमांसकतार्किकयोः जल्पकथा यदा चलति, तदा मीमांसकानां तार्किकान् प्रति अयम् अनुमानप्रयोगः। प्रामाण्यं स्वतोग्राह्यं हेतुः कोऽपि अस्तु, हेतोर्विषये अधुना चर्चा मास्तु। प्रतिज्ञावाक्यं कीदृशं? प्रामाण्यं स्वतोग्राह्यं। तदानीं तार्किकः पृच्छति, स्वतोग्राह्यत्वं भवता साध्यं क्रियते, तत् कीदृशं? तर्हि मीमांसकेन स्वकीयं मतं वक्तव्यं। प्रामाण्यं ज्ञानग्राहकसामग्रीग्राह्यं। सम्यक्। इदं श्रुत्वा तार्किको वदेत्, मम मतेऽपि इदमस्ति। मम मते अपि ज्ञानग्राहकसामग्रीग्राह्यमेव प्रामाण्यं। कथम् इति पश्यन्तु। प्रामाण्यं कया सामग्र्या गृह्यते? तन्मते नैयायिकमते प्रामाण्यं कया सामग्र्या गृह्यते? सफलप्रवृत्तिजनकत्वलिङ्गकपरामर्शादिघटितसामग्र्या प्रामाण्यं गृह्यते खलु? सम्यक्। ज्ञानस्य आकारः कः? अनुमितेराकारः कः? प्रमा। प्रामाण्यं तत्र विषयः। पूर्वोत्पन्नं ज्ञानं विषयो न वा? पर्वतो वह्निमान् इति ज्ञाने कः विषयः? वह्निः एव विषयो वा? पर्वतः अपि विषयः खलु? सम्यक्। पर्वतो वह्निमान् इत्यत्र पर्वतोऽपि विषयः, वह्निरपि विषयः। तद्वत् मम पूर्वोत्पन्नं ज्ञानं प्रमा इति यदि ज्ञानस्य आकारः, तर्हि तत्र कः विषयः? प्रामाण्यं विषयः। पूर्वोत्पन्नं ज्ञानं विषयो न वा? विषयः खलु? तर्हि प्रामाण्यं यथा विषयः, तद्वत् पूर्वोत्पन्नं ज्ञानमपि विषयः। तर्हि सा या सामग्री परामर्शादिः, सा सामग्री प्रामाण्यं गृह्णाति, ज्ञानमपि गृह्णात्येव खलु? तेन परामर्शेण या अनुमितिर्जायते, तस्याम् अनुमितौ पूर्वोत्पन्नं ज्ञानम् अपि विषयः, प्रामाण्यमपि विषयः। सम्यक्। तर्हि सा सामग्री कीदृशी? प्रामाण्यग्राहिका इति सत्यं, ज्ञानग्राहिका न वा? सा ज्ञानग्राहिका अपि खलु? ज्ञानमपि गृह्णाति खलु? तर्हि ज्ञानमपि गृह्णाति, प्रामाण्यमपि गृह्णाति, तर्हि ज्ञानग्राहकसामग्र्या एव प्रामाण्यं गृहीतं खलु? ज्ञानग्राहकसामग्री इत्युक्ते व्यवसायादिघटितसामग्री एका एव वर्तते वा? परामर्शोऽपि ज्ञानग्राहकसामग्री एव। सम्यक् अवगतं वा? तर्हि केवलं ज्ञानग्राहकसामग्रीग्राह्यं प्रामाण्यम् इत्युक्ते नैयायिकाः अपि अङ्गीकुर्वन्ति तत्। तन्मतेऽपि यया सामग्र्या प्रामाण्यं गृह्यते, सा सामग्री परामर्शादिः ज्ञानग्राहिका एव। तर्हि नैयायिकानां मते अपि ज्ञानग्राहकसामग्रीग्राह्यत्वं प्रामाण्ये अस्त्येव। सम्यक्। तर्हि यदि मीमांसकाः इत्थं प्रतिज्ञां कुर्युः, प्रामाण्यं ज्ञानग्राहकसामग्रीग्राह्यं, तर्हि किमपि अनिष्टमेव न स्यात् नैयायिकानां। सम्यक्। इष्टापत्तिं वदेयुः, सिद्धसाधनम् इति दोषो भवति। तन्मतेऽपि यया सामग्र्या प्रामाण्यं गृह्यते, सा सामग्री ज्ञानग्राहिका एव। ज्ञानं न गृह्णाति, प्रामाण्यमात्रं गृह्णाति इति नास्ति खलु? तर्हि ज्ञानग्राहकसामग्रीग्राह्यत्वं स्वतस्त्वम् इत्युक्ते अतिप्रसक्तिरस्ति। एतादृशं पारिभाषिकं स्वतस्त्वं तु नैयायिकानां मतेऽप्यस्ति। अतः मीमांसकैः किञ्चित् परिष्कृत्य वक्तव्यम् अस्ति। केवलं ज्ञानग्राहकसामग्रीग्राह्यत्वं स्वतस्त्वम्
इति पर्याप्तं नास्ति। नैयायिकानां मतेपि ज्ञानग्राहकसामग्री ग्राह्यत्वमस्ति। अतः मीमांसकानाम् आशयः कः इति सम्यक् जानन्तु। इयं कोटिः परिभाषायामस्ति। या काचित् ज्ञानग्राहकसामग्री प्रामाण्यं गृह्णाति इत्येतावता प्रामाण्यं स्वतो गृह्यते इति न वक्तव्यम्। अवगम्यते वा? या काचित् ज्ञानग्राहकसामग्री प्रामाण्यमपि अपि गृह्णाति इत्येतावता एव प्रामाण्यं स्वतो गृह्यते इति न वक्तव्यम्। किं तर्हि वक्तव्यम्? याः यावत्यश्च ज्ञानग्राहकसामग्र्यः सर्वाभिरपि सामग्रीभिः तन्निष्ठं प्रामाण्यं गृह्यते इति वक्तव्यम्। मीमांसकैः यदा उच्यते प्रामाण्यं स्वतो गृह्यते तस्य वचनस्य अयमाशयो न यया कयाचित् ज्ञानग्राहकसामग्र्या प्रामाण्यमपि गृह्यते इति आशयो न। या च यावती च ज्ञानग्राहकसामग्री सा सर्वापि प्रामाण्यं गृह्णाति चेदेव प्रामाण्यं स्वतो गृह्यते। पश्यतु, नैयायिकमते ज्ञानग्राहकसामग्री या वर्तते व्यवसायादि घटितसामग्री तया प्रामाण्यं न गृह्यते। किन्तु अन्या ज्ञानग्राहकसामग्री वर्तते परामर्शादिः, तया तु प्रामाण्यं गृह्यते। तर्हि याः यावत्यः ज्ञानग्राहकसामग्र्यः सर्वाः प्रामाण्यं गृह्णन्ति वा? नैयायिकमते न। अतः प्रामाण्यं परतो गृह्यते तन्मते। तर्हि किं वक्तव्यम्? यावत् ज्ञानग्राहकसामग्री ग्राह्यत्वम् अपेक्षितम्। यावत्त्वं सामग्र्यां विशेषणम् इत्युक्ते भाषामर्यादाम् अनुसृत्य वक्तव्यं चेत् यावत् ज्ञानग्राहकसामग्री ग्राह्यम् इति वक्तव्यम्। स्पष्टप्रतिपत्त्यर्थं वक्तव्यं चेत् ज्ञानग्राहक यावत् सामग्री ग्राह्यत्वम् इति। यावत्त्वं नाम साकल्यं। सर्वाः अपि ज्ञानग्राहिकाः सामग्र्यः यथा ज्ञानं गृह्णन्ति तथा तन्निष्ठं प्रामाण्यमपि गृह्णन्ति चेत् प्रामाण्यं स्वतो गृह्यते इति व्यवहारः। अन्यथा किं स्यात्? नैयायिकमते प्रामाण्यं यया सामग्र्या गृह्यते सा सामग्री ज्ञानमपि गृह्णाति इत्येतावता ज्ञानग्राहकसामग्री ग्राह्यत्वं तन्मतेपि अस्ति। सम्यक्। अतः प्रामाण्यं स्वतः गृह्यते इत्यस्य प्रामाण्यं ज्ञानग्राहकसामग्री ग्राह्यम् इति एतावानेव अर्थः न। प्रामाण्यं यावत् ज्ञानग्राहकसामग्री ग्राह्यम्। अवगम्यते वा? बह्व्यः सामग्र्यः ज्ञानं गृह्णन्ति। अत एव मया उक्तं प्रत्येकम् आचार्यस्य मते सामग्री भिद्यते खलु। सर्वापि सामग्री ज्ञानग्राहिका, सा सर्वापि सामग्री प्रामाण्यं गृह्णाति इति मीमांसकानां मतम्। या ज्ञानग्राहकसामग्री सा सर्वापि प्रामाण्यं गृह्णाति, अतः प्रामाण्यं स्वतः गृह्यते। नैयायिकानां मतं किमस्ति? काचित् ज्ञानग्राहकसामग्री प्रामाण्यं गृह्णाति, काचित् ज्ञानग्राहकसामग्री प्रामाण्यं न गृह्णाति। तर्हि प्रामाण्यं परतः गृह्यते। सम्यक्। इदानीं किं तर्हि? यावत् ज्ञानग्राहकसामग्री ग्राह्यत्वं स्वतस्त्वं स्वतोग्राह्यत्वं प्रामाण्ये वर्तते इत्युक्ते या काचित् ज्ञानग्राहकसामग्री प्रामाण्यं गृह्णाति इति न। याः ज्ञानं गृह्णन्ति ताः सर्वा अपि प्रामाण्यमपि गृह्णन्ति। यावत् ज्ञानग्राहकसामग्री ग्राह्यत्वम् अपेक्षितम्। सम्यक् वा? अवगतम्? इयं कोटिः दीपिकायाम् अस्त्येव, परिभाषायाम् अपि अस्ति इति कृत्वा मया अधुना उक्ता। यतोहि अस्माभिः पठनावसरे केवलं ज्ञानग्राहकसामग्री ग्राह्यम् इति खलु पठितम्। तथा सति कश्चित् दोषो भवेत्, सिद्धसाधनम् आक्षिप्तं भवेत् नैयायिकैः। तद्वारणार्थं साध्यस्वरूपं परिष्कर्तव्यं। प्रामाण्यं स्वतो ग्राह्यम् इत्युक्ते प्रामाण्यं यावत् ज्ञानग्राहकसामग्री ग्राह्यम् इति साध्यस्वरूपं परिष्कर्तव्यम् अस्ति। सम्यक् वा? अवगम्यते न वा? न अवगतं चेत् अवश्यं पृच्छन्तु। ज्ञानग्राहकसामग्री ग्राह्यत्वं
यदि साध्यं स्यात् तर्हि नैयायिकानां मते तत् साध्यं सिद्धमेव अस्ति। सम्यक्। तर्हि किं तेषां मते न सिद्धं तत् साधनीयं मीमांसकैः। या या ज्ञानग्राहकसामग्री सा सर्वापि प्रामाण्यं गृह्णाति इति सः नाङ्गीकरोति तर्हि तदेव साध्यं कर्तव्यं। यावत् ज्ञानग्राहकसामग्री ग्राह्यत्वं साध्यं। सम्यक्। तर्हि मतद्वयम् अवगतम् अस्ति। वेदान्तिनां मतमपि अत्यन्तं सरलं, किन्तु तद्मया प्रथमे दिने एव उक्तं। साक्षिस्वरूपं यैर्ज्ञायते तेषामेव अयं विषयः ज्ञातुं शक्यते। सम्यक्। तर्हि यैः पठितम् अस्ति, यैः प्रत्यक्षपरिच्छेदः सर्वांशेन दृष्टः अस्ति, तैः इदम् अवगन्तुं शक्यते। सम्यक्। इदानीं या या ज्ञानग्राहकसामग्री सा सर्वापि सामग्री प्रामाण्यं गृह्णाति इति मीमांसकानां मतं, व्यवहारे भाट्टनयः, अतः अस्माकमपि तदेव मतं। किन्तु भाट्टनयः इत्युक्ते ज्ञानमतीन्द्रियम् इत्यादिकं न कथयामः वयम्, अस्माकं तत्र विलक्षणमेव मतं वर्तते। सम्यक्। इदानीं घटेन्द्रियसन्निकर्षे जाते सति अयं घटः इत्याकारकं ज्ञानं जायते, सत्यं खलु? घटज्ञानम् अस्माकं मते कथं जायते? अस्माकं मते घटज्ञानं कथं जायते? केवलं घटेन्द्रियसन्निकर्षे सति इति नास्ति। अंतःकरणं चक्षुर्द्वारा विषयदेशं गत्वा विषयाकारेण परिणमते, सः परिणामः एव घटाकारा वृत्तिः इत्युच्यते। सा वृत्तिः जडा खलु? तर्हि ज्ञानत्वं कथम् आगच्छति वृत्तौ? वृत्तौ वृत्तिः किं करोति? चैतन्यस्य प्रतिफलनं करोति। तर्हि वृत्त्यवच्छिन्नचैतन्यम् इति वा वृत्तिप्रतिबिम्बितचैतन्यं वा अस्माकं मते जन्यज्ञानम् इदमेव वृत्तिज्ञानं गौणज्ञानम् इति व्यवह्रियते। सम्यक्। तर्हि घटज्ञानम् इत्युक्ते घटाकारान्तःकरणवृत्त्यवच्छिन्नचैतन्यम् इति सम्यक् ज्ञात्वा व्यवहारः। किन्तु सामान्यतः गौणप्रयोगः किं कथम् उच्यते? घटज्ञानम् इत्युक्ते घटाकारान्तःकरणवृत्तिः। सम्यक् अवगम्यते वा? अयं गौणः प्रयोगः। वृत्तौ ज्ञानत्वं वृत्तौ ज्ञानत्वोपचारात् इति पङ्क्तिरस्ति खलु? उपचारः इत्युक्ते गौणप्रयोगः इति खलु? गौणप्रयोगो वा अयम्? यद्यपि परिभाषायां विवरणपङ्क्तिः उदाहृता वृत्तौ ज्ञानत्वोपचारात्, वृत्तौ ज्ञानत्वम् उपचर्यते इत्युक्ते वृत्तिः ज्ञानत्वेन व्यवह्रियते, किन्तु सः गौणप्रयोगः इति चिन्तितं वा? अयं गौणप्रयोगो वा? अयम् अध्यासः, न तु गौणप्रयोगः। गौणप्रयोगः कदा? सिंहो माणवकः इति गौणप्रयोगः कदा कर्तुं शक्यते? सा भेदे ज्ञाते एव गौणप्रयोगः कर्तुं शक्यते। अस्माभिः इदानीं ज्ञायते वा? घटाकारावृत्तिरन्या चैतन्यमन्यत् इति ज्ञायते वा? किञ्चिदत्र उत्पद्यते, तदेव घटज्ञानम् इति व्यवह्रियते। शास्त्रकाराः विवेचयन्ति तत्र एकः अंशः अन्तःकरणस्य परिणामः, एकः अंशः चैतन्यस्य, तयोः परस्परम् अध्यासो भवति। इदं सर्वं शास्त्रज्ञाः विवेचयन्ति। अस्माकं विषयो वा इत्युक्ते अस्माकम् इदं प्रत्यक्षं वा? नास्ति खलु? तर्हि अयं गौणप्रयोगो न, आध्यासिकः प्रयोगः। अहं मनुष्यः इतिवत्, अहं मनुष्यः इति गौणप्रयोगो वा? नास्ति खलु? मनुष्यत्वं कुत्र? शरीरे। आत्मनि मनुष्यत्वमस्ति वा? नास्ति। अवगतं खलु? मनुष्यत्वं शरीरस्य धर्मः, आत्मा तु निर्गुणः निराकारः, तस्मिन् मनुष्यत्वं नास्ति। तथापि वयं किं वदामः? अहं मनुष्यः इति वदामः। भेदः ज्ञातः खलु? शरीरात्मनोः भेदः ज्ञातः खलु? तर्हि इतः परम् अयं गौणप्रयोगो भवतु। इदानीं भेदः ज्ञातः खलु? भेदः ज्ञातः खलु? आत्मा अन्यः, शरीरम् अन्यत्। मया
पदानि उच्यन्ते, शाब्दबोधो भवति न वा? तर्हि भेदः ज्ञातः एव खलु। अहम् आत्मा अन्यः, इदं शरीरम् अनित्यम् अशुद्धं नश्वरं मिथ्या, मनुष्यत्वं शरीरस्य धर्मः न आत्मनो धर्मः। मम उपन्यासः सम्यक् अस्ति खलु, अर्थः अवगम्यते। तर्हि इदानीं भेदज्ञानमस्ति खलु, भेदो ज्ञातः न वा? भेदः ज्ञातः। तर्हि इतः परं यदा अहं मनुष्यः इति प्रयोगः क्रियते तर्हि सः गौणप्रयोगः, सत्यं खलु? अथवा न ज्ञातं वा? शरीरात्मनोः भेदः ज्ञातो वा न वा तदुच्यताम्। शाब्दबोधः अनुभवः एव, अनुभवश्चतुर्विधः तार्किकाणां मते, अस्माकं मते पञ्चविधः। अनुभवः एव खलु, न अनुभूतमिति कथम्? शाब्दबोधः जातः न वा? तर्हि अनुभवोऽपि जातः एव। तर्हि गौणप्रयोगः, अहं मनुष्यः इति गौणप्रयोगः। भेदः ज्ञातः न वा? नैसर्गिकः लोकव्यवहारः सत्यं, किन्तु सः लोकव्यवहारः, अस्माकं शास्त्रज्ञानां व्यवहारः। शास्त्रं पठित्वा शरीरात्मनोः भेदं ज्ञात्वा न, इदानीं वदन्तु, अहं मनुष्यः इति अध्यासो वा गौणप्रयोगो वा? अध्यासः वा? भो, अहं कण्ठशोषं कृत्वा वदन्नस्मि शरीरम् अन्यत् आत्मा अन्यः, कुतो न ज्ञायते भवता? ज्ञातव्यं खलु। अस्तु, इदम् उच्यताम्, शुक्तिः रजतं वा? शुक्तिः अन्या, रजतम् अन्यत्, ज्ञायते भेदः? तथापि इदं रजतमिति वदति, किं न दृष्टम्? कस्य? भो, शुक्तिः रजतं वा? नास्ति। रज्जुः सर्पो वा? नास्ति इति उत्तरं सम्यक् नास्ति भो, न इति वक्तव्यम्। इत्युक्ते न शास्त्रीयं वदामि अहं, शास्त्रीयं नास्ति इत्युक्ते अत्यन्ताभावपरत्वम् अस्ति। अन्योन्याभावः बोधनीयः चेत् न इति वक्तव्यम्। घटः पटो वा? घटः पटो न इति सम्यक्, अन्यथा न चिन्तयतु। शास्त्रे तथा अस्ति। नास्ति इत्युक्ते भूतले घटो नास्ति इत्युक्ते अत्यन्ताभावः, घटः पटो न इत्युक्ते भेदः। सम्यक्, शुक्तिः रजतं वा? न, सम्यक् भेदः ज्ञातः खलु। शुक्तिरजतयोर्वैलक्षण्यम् अवगम्यते खलु, रज्जुसर्पयोर्वैलक्षण्यम् अवगम्यते खलु। तर्हि किमर्थं रज्ज्वाम् अयं सर्पः इति भ्रमो भवेत्? भेदस्तु ज्ञातः। न ज्ञातः वा? तत्काले यदा यदा तस्य महात्मनः भ्रमः अस्ति, अयं सर्पः, तत्काले तं पृच्छन्तु, रज्जुः सर्पो वा? न इत्येव वदिष्यति। मम विवक्षा अवगता वा? सः तत्र सर्पं पश्यन्नस्ति, तत्काले पृच्छतु, रज्जुः सर्पो वा? रज्जुः सर्पो न इति वदिष्यति। अयं तु सर्पः इत्येव तस्य भ्रमः। तत् कथम्? भो, प्रातिभासिकसत्ता उत्पद्यते वा? प्रातिभासिकसत्ता न उत्पद्यते भो। वस्तुतः अत्यन्तं सरलम् उत्तरमस्ति, किञ्चित् जागरूकतया श्रोतव्यम्। शुक्तिः रजतं न इति जानतः पुरुषस्यापि शुक्तिकायाम् इदं रजतम् इति भ्रमः भवति। तत्र किं कारणम्? दोषाः नाम अहं किम् उपपादयितुम् इच्छामि इत्युक्ते भेदज्ञानमस्ति चेदपि भ्रमो भवति खलु। तत्र किं कारणं? दोषास्तु भ्रमं प्रति दोषः कारणं, तत् सिद्धमेव। तद्विषये इदानीं मम विवक्षा नास्ति, तत् सिद्धमेव। दोषः कश्चिदस्ति, तत् कारणम् इति सम्यक्। मम इदानीं किं वक्तव्यमस्ति? शुक्तिः रूप्यं न, शुक्तिः रजतं न इति जानन्नपि इदं रजतम् इति भ्रमः कथं भवेत् इति प्रश्नः। उत्तरं किं? भोः, इदं रजतम् इति भ्रमस्य विरोधी ज्ञानं शुक्तिः रजतं न इति न।
अवगम्यते वा? इदं रजतम् इति भ्रमः, तस्य विरोधि ज्ञानं किं? शुक्तिरजतं न इति वा? इदं रजतं न इति ज्ञायते चेदेव इदं रजतम् इति न अनुभूयते। सम्यक् वा? रज्जुः सर्पो न इति सम्यक् जानन्नपि अहं मार्गं प्रति नाम मार्गेण गच्छामि चेत् तत्र अन्धकारः अस्ति, भ्रान्तिर्भवति, भयं भवति, सर्वं भवति। किं मम ज्ञानं नास्ति वा? रज्जुः सर्पः इति चिन्तितं वा मया? न, रज्जुः सर्पः न इति जानामि, किन्तु अयं सर्पः इति भ्रमो भवति खलु। किं कारणम्? अयं सर्पः इति भ्रमस्य विरोधि ज्ञानम् अयं सर्पो न इति ज्ञानम्। रज्जुः सर्पो न इति ज्ञानस्य अस्य च कोऽपि विरोधः एव नास्ति। सम्यक् वा? तर्हि शरीरम् अन्यत्, आत्मा अन्यः इति ज्ञातं खलु। तर्हि अहं मनुष्यः इति किमर्थमुच्यते इत्युक्ते अहं मनुष्यः इति ज्ञानस्य विरोधि ज्ञानम् अहं मनुष्यो न तज्ज्ञातं वा उच्यताम्। अहं मनुष्यो न इति ज्ञातं वा? किं ज्ञातम् अस्माभिः? शरीरम् अन्यत्, आत्मा अन्यः। सम्यक् खलु? अहं मनुष्यो न इति ज्ञातं वा? नास्ति खलु। तर्हि अहं मनुष्यः इति अध्यासः अनुवर्तते। अहं मनुष्यो न इति यस्य ज्ञानमस्ति तस्य अहं मनुष्यः इति भ्रमो न भवति। अस्माभिः किं ज्ञातमस्ति एतावता वेदान्तशास्त्रं 5 वर्षाणि पठित्वा? किं ज्ञातं? शरीरम् अन्यत्, आत्मा अन्यः इति ज्ञातं वा? तदपि न ज्ञातं, तदपि न ज्ञातं। शरीरम् अन्यत्, आत्मा अन्यः इत्यपि न ज्ञातम् अस्माभिः। अस्माभिः किं ज्ञातं? तत्र अन्यथा न चिन्तयन्तु, वस्तुस्थितिं वदामि। अस्माभिः किं ज्ञातम् इति वदामि। शरीरम् अन्यत्, आत्मा अन्यः इति उपनिषद् वदति, तावदेव ज्ञातम्। सत्यं खलु? आचार्याः एवं वदन्ति, उपनिषदि एवम् उक्तमस्ति, एवं तत्र युक्तिर्वर्तते, तावदेव खलु ज्ञातं। शरीरम् इदानीं शैत्यम् अनुभूयते न वा? शैत्यमस्ति न वा? बुभुक्षा भवति न वा? तर्हि शरीरं, बुभुक्षा तु शरीरस्य, अहं तु नित्यशुद्धचैतन्यम् इति कस्यापि ज्ञायते वा? न ज्ञायते। उपनिषत् तथा वदति इति एतावदेव ज्ञायते। सम्यक् वा? उपनिषद् वदति शरीरम् अन्यत्, आत्मा अन्यः इति। अहं न वदामि, उपनिषद् वदति। सम्यक्? मम आचार्याः एवं पाठितवन्तः। आचार्यैर्ज्ञातं वा? आचार्याः उक्तवन्तः उपनिषदि एवम् अस्ति इति। सम्यक् अवगम्यते? अतः एते सर्वेपि गौणप्रयोगाः न, अध्यासः एव अस्ति। अध्यासः एव। वृत्तौ ज्ञानत्वोपचारादित्यत्रापि वृत्तौ ज्ञानत्व आरोपादित्येव अर्थः। अध्यासः सः। प्रकृतमनुसरामः। घटज्ञानमित्युक्ते वृत्तिरूपं ज्ञानं। वृत्तिरूपं ज्ञानं कथं गृह्यते? घटः वृत्त्या विषयीक्रियते। वृत्तिः कथं ज्ञायते इत्युक्ते ज्ञानज्ञानं किम्? अस्माकं मते अनुव्यवसायस्य अपेक्षा नास्ति। आदौ अयं घटः इत्याकारकं ज्ञानं, द्वितीयक्षणे घटमहं जानामि इति अनुव्यवसायः इति अपेक्षा नास्ति। तर्हि वृत्तिः कथं ज्ञायते अस्माकं मते? साक्षिणा ज्ञायते। साक्षिभास्यं। सत्यं खलु? साक्षिभास्यं सुखं दुःखं वृत्तिः अंतःकरणस्य अंतःकरणं तद्गतधर्माः सर्वेपि साक्षिभास्याः। सम्यक् वा? वृत्त्या सह पुनः कश्चित् सन्निकर्षः अपेक्षितः इति नास्ति खलु? तर्हि प्रामाण्यस्य आश्रयः वृत्तिज्ञानं, तद्ग्राहकं साक्षी। सम्यक्? तेन साक्षिणा यदा वृत्तिर्गृह्यते तदा तन्निष्ठं प्रामाण्यमपि गृह्यते इति वेदान्तमतम्। सम्यक् वा? मीमांसकमतवदेव, किन्तु सामग्री कापि विलक्षणा सामग्री नापेक्षिता। साक्षी अस्ति खलु? सः साक्षी स्वाध्यस्तं सर्वं गृह्णाति। सम्यक् वा? अवगम्यते? अंतःकरणधर्माः ये योग्याः ते सर्वेपि साक्षिणा भास्यन्ते। ये अयोग्याः तद्विषये क्लेशो नास्ति। धर्माधर्मादिकमपि अंतःकरणे वर्तते, तत्कुतो न भासते इत्युक्ते ते प्रत्यक्षयोग्याः एव न,
अस्य प्रश्नस्य एकाकिना वेदान्तिना उत्तरं वक्तव्यं नास्ति। धर्मः कुतः न प्रत्यक्षीकर्तुं शक्यते इत्युक्ते किम् अयं वेदान्तिनं प्रति प्रश्नः? सर्वेषां दार्शनिकानां मते फलबलकल्प्यस्वभाव एव शरणं। सम्यक् वा? तथा च किं जातं? वृत्तिः इत्युक्ते अन्तःकरणवृत्तिः खलु। सा वृत्तिः केन भास्यते इत्युक्ते वृत्तिः केन गृह्यते? साक्षिणा गृह्यते। सः साक्षी किं करोति? यदा वृत्तिं गृह्णाति तदा तन्निष्ठं प्रामाण्यमपि गृह्णाति। सम्यक्। तर्हि साक्षिणा वृत्तिः यदा गृह्यते तदा तन्निष्ठं प्रामाण्यमपि गृह्यते। सम्यक्। तर्हि ज्ञानग्राहकसामग्रीग्राह्यत्वम् अस्ति प्रामाण्ये। अतः वेदान्तिनां मते अपि प्रामाण्यं स्वतो गृह्यते। सम्यक् अवगतं वा? अवगतम्? इदानीम् एका चर्चा। इदानीं वस्तुतः चिन्तनीयं, सर्वेषां दार्शनिकानां मतं तु अस्माभिः अवगतम्। इदानीं वस्तुतः चिन्तनीयं, मीमांसकाः वदन्ति प्रामाण्यं स्वतः गृह्यते इति। इत्युक्ते ज्ञानं गृहीतं चेत् गृह्यमाणं ज्ञानं प्रमात्वेनैव गृह्यते। आदौ ज्ञानं गृह्यते, पश्चात् अन्यया सामग्र्या प्रामाण्यं गृह्यते इति नास्ति। मीमांसकयोः द्वयोरपि मते, पूर्वमीमांसक उत्तरमीमांसकयोः मते प्रामाण्यं स्वतः गृह्यते। सम्यक् वा? तर्हि कदापि संशयः एव न स्यात्। पश्यन्तु, दूरे जलं दृश्यते, सः प्रदेशः जलवान् इति ज्ञानं जायते। सम्यक्। तादृशज्ञानवानहम् इत्यपि अनुव्यवसायो जायते। किन्तु तथापि कदाचित् प्रामाण्यनिश्चयो नास्ति इति अपि दृष्टम्। सर्वदा ज्ञानं यदा गृह्यते तदानीं प्रमात्वेनैव गृह्यते वा? तत्र गत्वा पश्यति जलं न लभते चेत् किं क्रियताम्? अवगम्यते? प्रामाण्यं स्वतो गृह्यते इति उच्यते चेत् कः क्लेशः? कदाचिदपि प्रामाण्यसंशयो न स्यात्। किन्तु प्रामाण्यसंशयो भवति खलु। अहं घण्टाद्वयं पाठयामि, सर्वांशेन अवगम्यते वा? भवताम् आत्मनि मनसि वा समवायेन तादात्म्येन वा उत्पन्नं ज्ञानं परमात्मकमेव इति निश्चयेन वक्तुं शक्यते वा? तर्हि प्रामाण्यं न गृहीतमिति खलु अर्थः। प्रामाण्यविषयकः संशयः जायते चेत् प्रामाण्यं न गृहीतम्। सत्यं, ज्ञानं तु उत्पन्नं, तद् ज्ञानं प्रमाण वा इति संशयः अस्ति न वा? अहं वाक्यं वदामि, सम्यक्, भवतां शाब्दबोधो जायते, शाब्दबोधः जातः इत्यपि ज्ञायते खलु। शाब्दबोधः जातः इति ज्ञायते न वा? वेदान्तमते तु साक्षिणा एव भास्यते ज्ञानं, वृत्तिरूपं ज्ञानं साक्षिभास्यं, तर्हि ज्ञायते एव। प्रामाण्यं निश्चितं वा? कदाचित् संशयो भवति खलु। सर्वदा भवति इति अहं न वदामि, किन्तु कदाचित् संशयः, यदि प्रामाण्यसंशयो भवति तर्हि प्रामाण्यं न गृहीतमित्येव खलु अर्थः। प्रामाण्यसंशयः अनुभवसिद्धो न वा? कदापि भवतां प्रामाण्यसंशयो न भवति वा? भवति खलु। तर्हि प्रामाण्यसंशयो भवति इत्यनेन किं ज्ञातुं शक्यते इत्युक्ते प्रामाण्यं न गृहीतम्, अतः संशयः। प्रामाण्यं यदि गृहीतं स्यात् तर्हि संशयो भवेद्वा? निश्चयात्मकं ज्ञानमेव खलु। यतः संशयो भवति, यतः प्रामाण्यविषयकः संशयो भवति, अतः किं चिन्तनीयं? प्रामाण्यं न गृहीतम्। अत एव तादृशस्थले प्रवृत्तिं सम्पाद्य प्रामाण्यनिश्चयः। दूरे जलं दृश्यते, किन्तु वस्तुतः तत् जलम् अस्ति न वा इति समीपं गत्वा परीक्षां कृत्वा ज्ञातव्यम्। जलं प्राप्यते चेत् मम पूर्वोत्पन्नं ज्ञानं प्रमा, सफलप्रवृत्तिजनकत्वात्। जलं न प्राप्यते चेत् मम पूर्वोत्पन्नं ज्ञानं भ्रमः, निष्फलप्रवृत्तिजनकत्वात् इति अनुमानेन खलु प्रामाण्यं निश्चीयते। भवता मीमांसकेन कथं वक्तुं शक्यते प्रामाण्यं स्वतो ग्राह्यमिति? बहुत्र प्रामाण्यसंशयः दृष्टः। सम्यक् इति नैयायिकानां वादः।
अवगम्यते वा? किं भाति? प्रामाण्यसंशयस्तु भवति। तथापि मीमांसकाः वदन्ति प्रामाण्यं स्वतः गृह्यते। नैयायिकमतं सम्यक् खलु? अस्माकम् अनुभव आरूढं किञ्चित् वदन्तु। भवतां कः अनुभवः? गृह्यमाणं ज्ञानं प्रमात्वेनैव गृह्यते इति अस्ति वा? प्रामाण्यसंशयो भवति खलु? तर्हि प्रामाण्यसंशयो भवति इत्यस्य कोऽर्थः? प्रामाण्यं न गृहीतमित्यर्थः। प्रामाण्यग्रहणार्थं परीक्षा कर्तव्या न वा? परीक्षया प्रामाण्यं निश्चीयते। इदानीम् अत्र पुरतः घटः अस्ति, तद्विषये प्रामाण्यसंशयो न भवति चेदपि कुत्रचित् भवति खलु? सर्वत्र प्रामाण्यसंशयः एव इति अहं न वदामि, किन्तु कुत्रचित् भवति खलु? तर्हि प्रामाण्यं न गृहीतमित्येव आशयः। तर्हि प्रामाण्यं कथं गृह्यते? ज्ञानग्राहकसामग्र्या न गृहीतं, भिन्नसामग्री अपेक्षिता। का सा सामग्री? सफलप्रवृत्तिजनकत्वलिङ्गकपरामर्शादिघटितसामग्री। तया सामग्र्या खलु प्रामाण्यं गृहीतं। सम्यक्। तर्हि नैयायिकमतं समीचीनमिति भाति। प्रामाण्यं परतः गृह्यते इत्युक्ते मीमांसकैस्तत्र किम् उत्तरं वक्तव्यं? भवदुक्तं सत्यं, कदाचित् प्रामाण्यसंशयो भवति, किन्तु यत्र प्रामाण्यसंशयो भवति तत्र प्रामाण्यं न गृहीतमित्यपि सत्यं। तादृशस्थले भवदुक्तप्रकारेण अनुमानेन सामग्र्यन्तरम् उपयुज्य समर्थप्रवृत्तिजनकत्वादिलिङ्गकपरामर्शादिघटितसामग्र्या प्रामाण्यं गृह्यते इत्यपि सत्यम्। किन्तु पश्यन्तु, मीमांसकानां मतं सम्यक् जानन्तु। अस्माभिः इदं न अस्माभिः इत्युक्ते मीमांसकैः प्रामाण्यं स्वत एव गृह्यते इति न उक्तम्। स्वतः अपि गृह्यते, सम्यक् वा? अथवा प्रामाण्यं स्वतः गृह्यते एव इत्यपि न उक्तम्। कदाचित् प्रामाण्यं न गृह्यते, कदाचित् गृह्यते, सम्यक् वा? स्वतो ग्राह्यत्व योग्यत्वम् अस्ति इत्याशयः। सर्वदा प्रामाण्यं परतः एव गृह्यते इति न, बहुत्र प्रामाण्यं स्वतः अपि गृह्यते इति अस्माकम् आशयः। यत्र प्रामाण्यं न गृहीतं तत्र परतः गृह्यताम्। अवगम्यते वा? नैयायिकानां महान् आग्रहः कुत्र इत्युक्ते प्रामाण्यं स्वतो गृह्यते इति उच्यते चेत् प्रामाण्यसंशयो न स्यात्, किन्तु प्रामाण्यसंशयो भवति। अतः कथं भवान् वदति प्रामाण्यं स्वतः गृह्यते इति? अहम् उत्तरं वदामि। मया इदं कदा उक्तं? प्रामाण्यं स्वतः एव गृह्यते इति न उक्तं, प्रामाण्यं स्वतः गृह्यते इति उक्तं। यत्र न गृहीतं तत्र किञ्चित् कारणमस्ति इति कृत्वा न गृहीतं। यत्र कश्चित् दोषः अस्ति तत्र प्रामाण्यं न गृह्यते। तादृशस्थले भवदुक्तप्रकारेण प्रकारान्तरेण प्रामाण्यग्रहणस्य अपेक्षा अस्ति। किन्तु एतावता बहुषु स्थलेषु प्रामाण्यं गृह्यमाणं ज्ञानं प्रमात्वेन गृहीतमेव, तादृशस्थलेऽपि परतः एव गृह्यते इति किमर्थं तव आग्रहः? अवगम्यते वा? अतः प्रामाण्यं स्वतोग्राह्यम् इत्यस्य प्रामाण्यं यावज्ञानग्राहकसामग्रीग्राह्यम् इति अस्ति खलु? तत् इतोपि किञ्चित् परिष्कारं कुर्मः चेत् सम्यक् भवति। यत्र दोषो नास्ति तत्र प्रामाण्यं यावज्ञानग्राहकसामग्रीग्राह्यं भवति। सम्यक्। यत्र दोषः अस्ति तत्र त्यजन्तु, तत्र प्रामाण्यं स्वतः न गृह्यते चेत् कोऽपि क्लेशो नास्ति। सम्यक् वा? इत्युक्ते प्रामाण्यस्य स्वतोग्राह्यत्व योग्यत्वमस्ति इति। दोषो नास्ति चेत् स्वतो गृह्यते, दोषः अस्ति चेत् न गृह्यते, किन्तु परतः एव गृह्यते इति अस्माकम् आग्रहो नास्ति। सम्यक् वा? अवगम्यते? अवगतं वा? स्पष्टं खलु? किं ज्ञातव्यं? दोषाभावे सति यावज्ञानग्राहकसामग्रीग्राह्यत्वं प्रामाण्ये अस्ति इति एतावानेव आशयः। अथवा ज्ञानग्राहकसामग्रीग्राह्यत्वयोग्यत्वमस्ति। दोषः अस्ति चेत् न, योग्यत्वमिति ज्ञायते खलु?
प्रामाण्यस्य स्वतोग्राह्यत्वयोग्यत्वम् अस्ति। अस्य अर्थः ज्ञातुं शक्यते? अरण्ये कश्चित् दण्डो वर्तते, तस्मिन् दण्डे घटकारणत्वम् अस्ति वा इति पृच्छामि। तदेव योग्यः, तेन घटः न उत्पादितः इति अन्यदेतत्, किन्तु घटकारणत्वयोग्यत्वं वर्तते खलु, तद्वदेव प्रामाण्ये ज्ञानग्राहकसामग्रीग्राह्यत्वयोग्यत्वं वर्तते। दोषः अस्ति इति कृत्वा प्रामाण्यं न गृहीतं तदन्यत्, योग्यत्वं तु अस्ति। सम्यक्, तर्हि प्रामाण्ये स्वतोग्राह्यत्वं वर्तते इत्यस्य प्रामाण्ये यावत् ज्ञानग्राहकसामग्रीग्राह्यत्वयोग्यत्वं वर्तते। सम्यक् अवगतं वा? नैयायिकानां प्रधाना युक्तिः का आसीत्? यतः प्रामाण्य संशयो भवति अतः प्रामाण्यं न गृहीतम् इति अवश्यं वक्तव्यम् इति तेषां युक्तिः। अस्माकं का युक्तिः? मुरारिमिश्रस्य मते एकां युक्तिं वदामि, प्रामाण्यं स्वतः गृह्यते इत्यत्र एकां युक्तिं वदामि। तत् अत्र ग्रन्थे नास्ति, तथापि युक्त्या प्रतिपादितं चेत् किञ्चित् सम्यक् तिष्ठति इति कृत्वा एकां युक्तिं वदामि। सम्यक्, मुरारिमिश्रस्य किं मतम्? आदौ व्यवसायात्मकम् अयं घटः इति ज्ञानं जायते, पश्चात् घटमहं जानामि इति अनुव्यवसायो जायते, अनुव्यवसाये व्यवसायात्मकं ज्ञानम् अपि विषयः, तन्निष्ठं प्रामाण्यमपि विषयः। सम्यक्, इति तदीयं मतम्। इदानीं प्रामाण्यं विषयः, प्रामाण्यं विषयः इति तेन उपपादनीयं। तदर्थम् एकां युक्तिं वदति, एकां युक्तिं वदति। तां युक्तिं सम्यक् स्मरन्तु, अनन्तरं कन्फ्यूजन् न भविष्यति। घटम् अहं जानामि इति खलु ज्ञानस्य आकारः, इति खलु ज्ञानस्य आकारः। अस्मिन् ज्ञाने किं किं भासते इति उच्यताम्। घटम् अहं जानामि, अस्मिन् ज्ञाने किं किं भासते? व्यवसाये यद्यद् भासते तत्सर्वं भासते एव। आत्मा अपि भासते, ज्ञानम् अपि भासते इति खलु इदं स्पष्टमस्ति। व्यवसाये यद्यत् यो यः विषयः आसीत् सः सर्वोऽपि भासते एव, तेन सह आत्मा अपि भासते, ज्ञानम् अपि भासते। सम्यक्, केन इन्द्रियेण इदं सर्वं? मनसा। सम्यक्, ह्यः अस्माभिः सन्निकर्षः कः इत्यपि चिन्तितं। सम्यक् खलु? कः सन्निकर्षः? आत्मना सह संयोगः, ज्ञानेन सह संयुक्तसमवायः, घटत्वादिना सह कः सन्निकर्षः? अलौकिकः सन्निकर्षः। सम्यक्, व्यवसाये यो यः विषयः सः सर्वोऽपि भासते खलु। व्यवसायात्मकं ज्ञानं कीदृशमासीत्? अयं घटः इति खलु। किं किं भासते तत्र? घटः, घटत्वं, तयोः सम्बन्धः सर्वोऽपि भासते खलु। इदं ज्ञानं कीदृशं? घटत्वप्रकारक घटविशेषक ज्ञानं। सम्यक्, तर्हि घटत्वं भासते, घटः भासते, घटे विशेष्यता भासते, घटत्वे प्रकारता भासते, तयोः सम्बन्धः भासते, सर्वं भासते खलु। व्यवसाये, व्यवसाये यद्यद् भासते तत्सर्वम् अनुव्यवसायेऽपि भासते इति वक्तव्यं। सम्यक्, इदं स्टेट्मेंट् स्मरन्तु। व्यवसाये यद्यद् भासते तत्सर्वम् अनुव्यवसाये भासते एव। सन्निकर्षः कः? ज्ञानलक्षणाप्रत्यासत्तिः। सम्यक्, इदमवगतम्। इदानीं वदन्तु, अयं घटः इति ज्ञाने प्रामाण्यं वर्तते खलु। प्रामाण्यस्य आकारः कः? घटत्ववद्विशेष्यक घटत्वप्रकारक ज्ञानत्वम्। इदं सर्वं भासते भोः अनुव्यवसाये। घटः भासते, घटत्वं भासते, घटे प्रकारता घटे विशेष्यता भासते, घटत्वे प्रकारता भासते, ज्ञानत्वं भासते, ज्ञानं भासते। तत् प्रामाण्यशरीरे यो यः पदार्थः प्रविष्टः अस्ति सः सर्वोऽपि भासते, प्रामाण्यं न भासते इति वक्तुं शक्यते वा? तत्र अयं घटः इति ज्ञाने कीदृशं प्रामाण्यं वर्तते? घटत्ववद्विशेष्यक घटत्व प्रकारक ज्ञानत्वरूपं प्रामाण्यम् अयं घटः इति ज्ञाने वर्तते। सम्यक्, इदं प्रामाण्यं सर्वांशेन भासते एव अनुव्यवसाये। घटः भासते, घटे विशेष्यता भासते, घटत्वं भासते,
तत्र प्रकारता भासते तेषां परस्परं यः सम्बन्धः अस्ति सोऽपि भासते यतो हि व्यवसाये भासते चेत् अनुव्यवसाये भासते एव एवं वक्तुं शक्यते वा घटः भासते तत्र ज्ञानलक्षणा प्रत्यासक्तिरस्ति घटत्वं भासते तत्र ज्ञानलक्षणा प्रत्यासक्तिरस्ति किन्तु तयोः सम्बन्धः न भासते इति वक्तुं शक्यते वा तत्रापि सा एव प्रत्यासक्तिर्भविष्यति सम्यक् तर्हि प्रामाण्यस्य सर्वांशेन यत् शरीरं वर्तते शरीरमिति अर्थः अवगम्यते खलु घटत्ववद् विशेषक घटत्वप्रकारक ज्ञानत्वम् इदं प्रामाण्यस्य शरीरम् इदं सर्वं भासते एव अनुव्यवसाये कथं नैयायिकैरकस्मादुच्यते नैव भासते इति अवगतं वा नैयायिकानां मते अपि इयमेव प्रक्रिया खलु अयं घटः इति व्यवसायात्मकं ज्ञानं जायते द्वितीयक्षणे घटमहं जानामि इति अनुव्यवसायात्मकं ज्ञानं जायते तैः किमुच्यते अनुव्यवसाये व्यवसायो विषयः किन्तु तन्निष्ठं प्रामाण्यं न विषयः अस्माभिः किं प्रष्टव्यं भोः प्रामाण्यस्य शरीरमेकवारम् उच्यतां तस्मिन् शरीरे यो यः पदार्थः प्रविष्टः अस्ति सः सर्वोऽपि अनुव्यवसाये भासते न वा केवलं पदार्थो भासते तेषां परस्परं सम्बन्धो न भासते इति भवता वक्तुं शक्यते वा यतो हि घटेन सह यः सन्निकर्षः घटत्वेन च सह यः सन्निकर्षः स एव सन्निकर्षः सम्बन्धेन सह अपि तर्हि घटत्ववद्विशेषक घटत्वप्रकारक ज्ञानत्वम् इति सर्वांशेन प्रामाण्यं कुतो न भाति अवगतम् इमां युक्तिं स्मरन्तु नैयायिकानां युक्तिः का यदि प्रामाण्यं स्वतो ग्राह्यं तर्हि प्रामाण्यसंशयो न स्यात् तत्र उत्तरं किम् यत्र प्रामाण्यसंशयो भवति तत्र दोषः अस्ति इति कृत्वा प्रामाण्यं न गृहीतम् प्रामाण्यं स्वतः एव गृह्यते इति अस्माकम् आग्रहो नास्ति प्रामाण्यं स्वतः गृह्यते स्वतः अपि गृह्यते एतावदेव अस्माभिरुक्तम् दोषो नास्ति चेत् ज्ञानग्राहकसामग्र्या प्रामाण्यं गृह्यते दोषः अस्ति चेत् न गृह्यते प्रामाण्ये ज्ञानग्राहकसामग्री ग्राह्यत्वयोग्यत्वं तु वर्तते तावन्मात्रेण मया प्रामाण्यं स्वतो गृह्यते इति उच्यते सम्यक् अस्ति अवगम्यते स्पष्टं खलु तर्हि प्रामाण्यं स्वतो गृह्यते इति विचारम् अधुना उपसंहरामः यतो हि इतोपि एकः अंशः वक्तव्यः खलु प्रामाण्यं स्वतः उत्पद्यते इति वक्तव्यं खलु प्रामाण्यं स्वतः गृह्यते इत्यस्य अर्थः सम्यक् ज्ञातः खलु इदानीं तर्हि द्वितीयं स्टेप् प्रामाण्यं स्वतः उत्पद्यते अत्र स्मर्तव्यः अंशः प्रामाण्यम् उत्पद्यते स्वतो वा परतो वा इति चिन्तयामः किन्तु उत्पद्यते इति गौणप्रयोगः अथवा पारिभाषिकः प्रयोगः प्रामाण्यं न उत्पद्यते प्रमैव उत्पद्यते प्रमा एव उत्पद्यते प्रामाण्यं न उत्पद्यते पश्यन्तु यदा घटः उत्पद्यते तदानीं घटत्वम् अपि उत्पद्यते इति उच्यते वा घटत्वम् उत्पद्यते वा तर्हि किं घटत्वस्य किं भवति घटः खलु उत्पद्यते घटत्वं किं डैश् नाम काचित् क्रिया अपेक्षिता घटः उत्पद्यते घटत्वं डैश् घटत्वं पूर्वमेव वर्तते खलु अनुभूयते वा अनुवर्तते वा अनुवर्तते वा वो घटः अधुनैव उत्पन्नः घटत्वं तु नित्यं नित्यं खलु तर्हि किं भवति घटत्वं सम्बध्यते अधुना घटः उत्पन्नः खलु तेन घटेन सह घटत्वस्य सम्बन्धो भवति एतावत्पर्यन्तम् अनुत्पन्ने घटे घटत्वम् आसीत् इति वक्तुं न शक्यते सत्कार्यवादिनः न नैयायिकाः घटः तु अधुनैव उत्पन्नः पूर्वं नासीदेव घटत्वं कुत्र आसीत् इत्युक्ते अन्येषु घटेषु आसीत् तद् अनेन सह अपि इदानीं सम्बध्यते
इदानीं सम्बध्यते वा अभिव्यज्यते वा किं भवति इति मम विवक्षा नास्ति। मम विवक्षा का इत्युक्ते यद्यपि प्रामाण्यम् उत्पद्यते इति व्यवहारः, किन्तु वस्तुतः प्रामाण्यस्य उत्पत्तिर्नास्ति, प्रमायाः एव उत्पत्तिः। सम्यक्? प्रमा उत्पद्यते, जायमानं ज्ञानं प्रमात्वेनैव जायते चेत् प्रामाण्यं स्वतः उत्पद्यते इति। सम्यक्? तत्र पारिभाषिकी उत्पत्तिरस्ति। वस्तुतः प्रामाण्यम् उत्पद्यते, घटः यथा उत्पद्यते तद्वत् प्रामाण्यम् उत्पद्यते इति नास्ति। सम्यक्? प्रयुक्तं भवति, न उत्पद्यते, प्रयुक्तं भवति। प्रामाण्यं तत्र ज्ञाने प्रयुक्तं भवति। सम्यक्? अयं प्रथमः अंशः ज्ञातव्यः। प्रामाण्यम् उत्पद्यते इति गौणः प्रयोगः। सम्यक्? उत्पत्तिर्मुख्या न विवक्षिता अस्ति। तर्हि इदानीम् अर्थः वक्तव्यः। स्वतः उत्पद्यते इत्यस्य कोऽर्थः, परतः उत्पद्यते इत्यस्य कोऽर्थः। सम्यक्? स्वतः गृह्यते इत्यस्य कोऽर्थः इति अवगतं, परतः गृह्यते इत्यस्य अर्थः अवगतः। तद्वत् अधुना किम् अवगन्तव्यं? प्रामाण्यं स्वतः उत्पद्यते इति वाक्यस्य अर्थः अवगन्तव्यः। तत्र प्रथमः अंशः मया उक्तः, उत्पत्तिः मुख्या न अत्र, प्रमा एव उत्पद्यते। उत्पन्नायां प्रमायां प्रामाण्यं प्रयुक्तं भवति, प्रामाण्यं प्रयुक्तं प्रयुज्यते, न तु उत्पद्यते। सम्यक्? ज्ञानसामान्यस्य या सामग्री, ज्ञानसामान्यस्य या सामग्री, सा सामग्री प्रामाण्यं प्रयोजयति इति अर्थः। प्रामाण्यं स्वतः उत्पद्यते इत्यस्य कोऽर्थः? ज्ञानसामान्यसामग्री प्रयोज्यं प्रामाण्यम् इत्यर्थः। ज्ञानसामान्यस्य या सामग्री, सा सामग्री पर्याप्ता इति। सामग्री विशेषः नापेक्षितः। ज्ञानसामान्य सामग्री प्रयोज्यं प्रामाण्यम् इति अर्थः। प्रामाण्यं स्वतः उत्पद्यते इति वाक्यस्य प्रामाण्यं ज्ञानसामान्य सामग्री प्रयोज्यम् इत्यर्थः। पश्यन्तु, प्रामाण्यं स्वतः गृह्यते इति वाक्यस्य कोऽर्थः? ज्ञानग्राहक सामग्री ग्राह्यं भवति इत्यर्थः। तद्वदेव प्रामाण्यं स्वतः उत्पद्यते इति वाक्यस्य कोऽर्थः? प्रामाण्यं ज्ञानसामान्य सामग्र्या प्रयुज्यते। सम्यक्? तर्हि उत्पद्यते इति पारिभाषिकं पदमिति आगतं, प्रयुज्यते इत्येव तस्य व्याख्यानं क्रियते। प्रामाण्यं ज्ञानसामान्य सामग्री प्रयोज्यं। प्रामाण्यस्य उत्पत्तौ स्वतस्त्वं वर्तते इत्यस्य प्रामाण्ये ज्ञानसामान्य सामग्री प्रयोज्यत्वं वर्तते इत्यर्थः। सम्यक् वा? अधिकः गुणः नापेक्षितः। प्रामाण्यं तत्र भवेत् चेत् उत्पद्यमाने ज्ञाने प्रमात्वं भवेत् चेत् ज्ञानसामान्य सामग्री पर्याप्ता। अधिकः कोऽपि गुणः नापेक्षितः। गुणः इत्युक्ते पदार्थः। गुणः इत्युक्ते नैयायिकानां गुणः इति न, कश्चिदपि किमुच्यते, अन्यत् किमपि सहकारी कारणं नापेक्षितमिति। ज्ञानं कयाचित् सामग्र्या उत्पद्यते खलु, ज्ञानसामान्य, कयाचित् इति मास्तु, ज्ञानसामान्य सामग्री इति पदस्य अर्थः अवगतो वा? ज्ञानसामान्य सामग्री। पश्यन्तु, आदौ ज्ञानसामान्य सामग्री इत्यत्र कथं समासः? ज्ञानसामान्यस्य सामग्री इति। ज्ञानसामान्यस्य सामग्री, ज्ञानत्वावच्छिन्नस्य सामग्री, सकलज्ञानस्य का सामग्री? पश्यतु, प्रत्यक्षज्ञानस्य चक्षुः, किन्तु सर्वस्य ज्ञानस्य चक्षुः सामग्री वा? अनुमितेः
अनुमानं, किन्तु अनुमानं प्रत्यक्षस्य सामग्री वा नास्ति। तर्हि ज्ञानत्वावच्छिन्नस्य का सामग्री? आत्ममनस्संयोगादिः भोः। सर्वत्र ज्ञाने अपेक्षितः खलु आत्ममनस्संयोगः। आत्मा समवायिकारणम् आत्ममनस्संयोगादिकं सर्वम् अपेक्षितं न वा? ज्ञानसामान्यं प्रति यत् कारणं तदेव ज्ञानसामान्यसामग्र्यां प्रविशति। सम्यक् अवगतं? यत् यत् ज्ञानं तस्य उत्पत्त्यर्थं किम् अपेक्षितं? चक्षुः इति न। अनुमानम्, उपमानं, शब्दः, पदज्ञानम् इदं सर्वम् अपेक्षितं वा? तर्हि ज्ञानसामान्यसामग्री का? आत्ममनस्संयोगादिः। सम्यक् सा सामग्री अस्ति चेत् जायमानं ज्ञानं प्रमा भवति। नैयायिकैः किमुच्यते इत्युक्ते कश्चित् अधिकः गुणः अपेक्षितः इति वदति। ज्ञानसामान्यसामग्री न पर्याप्ता, अधिकः सहकारित्वेन कश्चिदपेक्षितः इति नैयायिकाः वदन्ति। सम्यक् वा? नैयायिकानां मते प्रामाण्यं परतः उत्पद्यते। परतः उत्पद्यते इत्यस्य कोऽर्थः? ज्ञानसामान्यसामग्री प्रयोज्यं न, किन्तु कश्चिद् अन्यः तत्र कारणविशेषः अपेक्षितः, तदानीमेव प्रमा भवति। सम्यक् वा? अवगम्यते? अस्माकं किं मतं? ज्ञानसामान्यसामग्री अस्ति चेत् जायमानं ज्ञानं प्रमा। सम्यक्? नैयायिकानां मतं किं? ज्ञानसामान्यसामग्री अस्ति चेत् प्रमैव जायते इति किं? कदाचित् भ्रमोऽपि जायेत। भ्रमं प्रति अपि आत्ममनस्संयोगादिः कारणमेव खलु। सर्वज्ञानं प्रति कारणं चेदेव ज्ञानसामान्यसामग्री इति वक्तुं शक्यते। तर्हि ज्ञानसामान्यसामग्री तु सर्वत्र अस्ति, तर्हि सर्वत्र प्रमैव जायेत, भ्रमः कुतो जायते इति नैयायिकानां वादः। अतः नैयायिकाः किं वदन्ति? ज्ञानसामान्यसामग्री प्रयुक्तं प्रामाण्यं न भवति, अन्यत् किमपि अपेक्षितं। जायमानं ज्ञानं प्रमा भवेद्वा भ्रमो भवेद्वा इत्यत्र अधिकं किमपि अपेक्षितं। सम्यक्? ज्ञानसामान्यसामग्री तु अस्ति, तेन सह दोषोऽपि अस्ति चेत् भ्रमः। दोषस्य अपोजिट् वर्ड् गुणः इति। सम्यक् वा? नैयायिकानां गुणः इति न, दोषस्य असाधारणसामग्री भ्रमस्य असाधारणसामग्री दोषः, तर्हि प्रमायाः असाधारणसामग्री गुणः इति अनेन अभिप्रायेण गुणशब्दः तत्र प्रयुक्तः अस्ति। सम्यक् वा? ज्ञानसामान्यसामग्री तु अस्ति एव सर्वत्र, किन्तु कदाचित् ज्ञानं प्रमात्मकं भवति, कदाचित् भ्रमात्मकं भवति। तत्र किं कारणं? दोषः अस्ति चेत् भ्रमात्मकं भवति, गुणः अस्ति चेत् प्रमात्मकं भवति इति नैयायिकाः वदन्ति। वयं किं वदामः? ज्ञानसामान्यसामग्री अस्ति चेत् प्रामाण्यं तत्र भवति, अधिकः कोऽपि गुणः नापेक्षितः। सम्यक्? प्रमायाः उत्पत्त्यर्थं प्रामाण्यस्य प्रयोजनार्थं कोऽपि अधिकः गुणः नापेक्षितः। ज्ञानसामान्यसामग्री अस्ति चेत् पर्याप्तं। किं भाति? सम्यक् अस्ति वा? कः प्रश्नः भविष्यति एतस्य उपरि? अयमेव प्रश्नः। तर्हि कदाचित् भ्रमो भवति खलु। ज्ञानसामान्यसामग्री तु सर्वत्र अस्ति एव, तर्हि सर्वदा यदि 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 प्रामाण्यं ज्ञानसामान्यसामग्री प्रयोज्यं भवेत् तर्हि सर्वदापि प्रमैव स्यात्, भ्रमो न स्यादेव। अतः नैयायिकैः किमुच्यते? प्रमायाः उत्पत्त्यर्थम् अधिकः कश्चित् गुणः अपेक्षितः। भ्रमस्थले आवयोः मत ऐक्यमेव। अप्रामाण्यं परतः एव, तन्मतेपि मम मतेपि। दोषः अस्ति चेदेव अप्रामाण्यं, तन्मतेपि मम मतेपि। किन्तु प्रामाण्यं प्रति तर्हि गुणः अपेक्षितः इति सः वदति। सम्यक् वा? अर्थः अवगम्यते? प्रामाण्यं स्वतः उत्पद्यते, परतः उत्पद्यते इति वाक्ययोः कः अर्थः इति चिन्त्यमानमासीत्। पश्यन्तु, अस्मिन्नेव सन्दर्भे
अन्यादृशः वाक्यप्रयोगः अपि मया उच्यते। प्रामाण्यस्य उत्पत्तौ स्वतस्त्वं, प्रामाण्यस्य उत्पत्तौ परतस्त्वम् इत्यपि व्यवहारः तत्र तत्र ग्रन्थेषु अस्ति। एवमेव प्रामाण्यस्य ग्रहे स्वतस्त्वं, प्रामाण्यस्य ग्रहे परतस्त्वम् इत्यपि व्यवहारः अस्ति। तर्हि प्रामाण्यस्य उत्पत्तौ स्वतस्त्वं वर्तते। अस्य कोऽर्थः? प्रामाण्यं ज्ञानसामान्यसामग्र्या प्रयुक्तं भवति, अधिकः कोऽपि गुणः नापेक्षितः। अप्रामाण्यस्य कृते तु दोषः अपेक्षितः, प्रामाण्यस्य ज्ञानसामान्यसामग्री पर्याप्ता, अधिकः कोऽपि गुणः नापेक्षितः इति मीमांसकानां मतम्। नैयायिकाः अत्र इमम् आक्षेपं कुर्वन्ति, यदि प्रामाण्यं ज्ञानसामान्यसामग्री प्रयोज्यं स्यात् तर्हि कदापि भ्रमः एव न स्यात्। यतोहि प्रामाण्यस्य प्रयोजनार्थं या सामग्री वर्तते ज्ञानसामान्यसामग्री खलु। ज्ञानसामान्यसामग्री इति उक्तत्वादेव सर्वज्ञानस्य सा सामग्री। आत्ममनस्संयोगादिः सर्वत्र वर्तते। तर्हि सर्वं ज्ञानं जायमानं प्रमैव स्यात्। अतः नैयायिकाः किं वदन्ति? तत्र तत्र अधिकः कश्चित् गुणः अपेक्षितः इति वदन्ति। सम्यक्। प्रामाण्यं ज्ञानसामान्यसामग्री प्रयोज्यं न, किन्तु अधिकं गुणम् अपेक्षते इति तार्किकाः वदन्ति। सम्यक्। प्रत्यक्षस्थले कः गुणः इत्युक्ते ज्ञानसामान्यसामग्री तु अस्ति एव, तेन सह अधिकः कः गुणः इत्युक्ते नैयायिकाः वदन्ति भूयोऽवयव इन्द्रियसन्निकर्षः। सम्यक्। अस्य पदस्य अर्थः ज्ञातुं शक्यते वा? इन्द्रियसन्निकर्षः ज्ञायते। भूयोभिः अवयवैः सह इन्द्रियस्य सन्निकर्षः अस्ति चेत् चक्षुषा जायमानं ज्ञानं प्रमात्मकं जायते। अवगन्तुं शक्यते वा? पश्यन्तु, घटविषयकं प्रत्यक्षज्ञानं चक्षुषा जायते इति वक्तव्यं। तच्च प्रत्यक्षज्ञानं भ्रमात्मकमपि स्यात् प्रमात्मकमपि स्यात्, किन्तु घटविषयकं प्रमात्मकं प्रत्यक्षज्ञानम् उत्पादनीयं चेत् तत्र किम् अपेक्षितं? भूयोभिः घटावयवैः सह सन्निकर्षः अपेक्षितः। घटे बहवः अवयवाः स्युः, सर्वांशेन सन्निकर्षस्तु न भवति। इदं जानन्ति खलु? कस्यचित् वस्तुनः दर्शनं भवति इत्युक्ते सर्वैः अवयवैः सह सन्निकर्षः नास्ति। यावान् भागः दृश्यते खलु तत्रैव सन्निकर्षः। पृष्ठतः दृश्यते वा? तत्र सन्निकर्षो नास्ति इति कृत्वा। सम्यक्। तर्हि भूयांसः अवयवाः सन्निकृष्टाश्चेत् प्रत्यक्षज्ञानं प्रमात्मकं भवति इति नैयायिकाः वदन्ति। सम्यक् वा? ज्ञानसामान्यसामग्री सर्वत्र अस्ति, तावता प्रामाण्यं न प्रयुज्यते। प्रामाण्यं कदा प्रयुक्तं भवति? यदि प्रत्यक्षस्थले यदि भूयोऽवयव इन्द्रियसन्निकर्षो वर्तते तर्हि चक्षुषा जायमानं प्रत्यक्षज्ञानं प्रमात्मकं जायते। सम्यक् अवगतम्? अनुमितिस्थले कः गुणः? सल्लिङ्गकपरामर्शः अपेक्षितः। परामर्शे यः हेतुः सः सद्धेतुर्भवेत्। सद्धेतुः ज्ञायते खलु? हेतुः द्विविधः, सद्धेतुः असद्धेतुश्च। असद्धेतुः इत्युक्ते हेतुः न हेत्वाभासः सः। सम्यक्। तर्हि सद्धेतुः इत्युक्ते निर्दुष्टो हेतुः, यत्र एकोऽपि हेत्वाभासो नास्ति, तादृशः हेतुरस्ति चेत् तादृश सल्लिङ्गकपरामर्शः, सद्धेतुकपरामर्शः समीचीनः। हेतुः यस्मिन् परामर्शे सः परामर्शः सल्लिङ्गकपरामर्शः। सम्यक्।
नाम हेतुः समीचीनः चेत् जायमानं ज्ञानं प्रमात्मकं जायते, हेतुः असमीचीनः चेत् जायमानं ज्ञानं जायमाना अनुमितिः भ्रमात्मिका भवति। सम्यक् वा अवगन्तुं शक्यते? एवं रूपेण तार्किकैः किं कृतं, प्रत्यक्षस्थले अयं गुणः अपेक्षितः, अनुमितिस्थले प्रामाण्यस्य प्रयोजनार्थम् अयं गुणः अपेक्षितः। अहं जागरूकतया पदप्रयोगं करोमि, प्रामाण्यस्य उत्पत्त्यर्थमिति न वक्तव्यं, प्रमायाः उत्पत्त्यर्थं, प्रामाण्यस्य प्रयोजनार्थं। प्रामाण्यं तु प्रयुक्तं भवति, न तु उत्पद्यते। इदं सम्यक् मनसि स्थापयन्तु। सम्यक् वा? प्रत्यक्षस्थले कः गुणः? भूयोवयव इन्द्रियसन्निकर्षः। सम्यक् इत्युक्ते प्रत्यक्षप्रमा यदि जायेत तर्हि भूयोवयव इन्द्रियसन्निकर्षः अपेक्षितः। ज्ञानसामान्यसामग्री पर्याप्ता न भवति, ज्ञानसामान्यसामग्री पर्याप्ता नास्ति, भूयोवयव सन्निकर्षः इति कश्चित् गुणः अपेक्षितः। सम्यक् प्रमात्मिका अनुमितिः जायेत चेत् सल्लिङ्गकपरामर्शः अपेक्षितः, तदानीमेव प्रमात्मिका अनुमितिर्जायते। ज्ञानसामान्यसामग्री एव अस्ति चेत् कदाचित् भ्रमोऽपि स्यात्। सम्यक् इति तैः किं कृतं, प्रत्यक्षस्थले अन्यः गुणः, अनुमितिस्थले अन्यः गुणः इति उक्तम्। अयमेव दोषः। प्रमायाः प्रयोजकः कश्चिदपेक्षितः खलु। प्रत्यक्षप्रमायः अन्यः प्रयोजकः, अनुमितिप्रमायाः अन्यः प्रयोजकः इति अनुगतं नास्त्येव। प्रमामात्रे अनुगतः गुणः अपेक्षितः खलु। यः गुणः अस्ति चेत् जायमानं ज्ञानं प्रमात्मकमेव भवेत्। तादृशं गुणं वदतु इत्युक्ते एकोऽपि गुणः नास्ति। सम्यक् वा? अस्माभिः यदा उच्यते ज्ञानसामान्यसामग्री पर्याप्ता इत्युक्ते सा सर्वत्र अस्ति, किन्तु भवता किमुच्यते, प्रत्यक्षस्थले अन्यः गुणः, अनुमितिस्थले अन्यः गुणः। सम्यक् इदम् अननुगतम् उक्तं, प्रमामात्रे अनुगतः गुणः त्वया न उक्तः इति तार्किकमते दोषः अस्ति। किञ्च इदम् अवगतं वा? प्रमायाः उत्पत्त्यर्थं गुणः अपेक्षितः इति तार्किकेण उच्यते। तर्हि एकः गुणः उच्यताम्। यः गुणः अस्ति चेत् जायमानं ज्ञानं प्रमा भवति। अनुगतः कोऽपि गुणः न उक्तः तेन। प्रत्यक्षस्थले अन्यः गुणः, अनुमितिस्थले अन्यः गुणः। तर्हि प्रमायाः प्रयोजको वा सः? प्रमायाः प्रयोजकः इत्युक्ते प्रमा सामान्यस्य प्रयोजको भवेत् खलु। अन्येन किमुक्तं, प्रमा विशेषस्य प्रयोजकः गुणः उक्तः। अवगम्यते? किञ्च यः गुणः उक्तः तत्रापि व्यभिचारः अस्ति। भूयोवयव इन्द्रियसन्निकर्षः अस्ति चेत् जायमानं प्रत्यक्षज्ञानं प्रमात्मकमेव जायते इति उक्तं खलु, तदपि बाधितम्। भूयोवयव इन्द्रियसन्निकर्षः अस्ति चेत् जायमानं ज्ञानं प्रमात्मकं भवति इति को निर्णयः? पीतशङ्खः इति एकः भ्रमः अस्ति। पीतशङ्खः इति भ्रमः श्रुतो वा? यस्य पित्तं वर्तते, जॉन्डिस् वर्तते। किं पित्तं? तत् सम्यक् सम्यक्। इदं किं भामत्याम् अस्ति। सम्यक्, सा प्रक्रिया समीचीना। इदानीं मम का विवक्षा इत्युक्ते, भूयोवयव इन्द्रियसन्निकर्षः अस्ति, तर्हि भ्रमः किमर्थम् उत्पन्नः? प्रमा खलु भवेत्। भवदुक्तप्रकारेण प्रत्यक्षप्रमायां कः गुणः? भूयोवयव इन्द्रियसन्निकर्षः इति उच्यते। तर्हि अत्र शङ्खस्य भूयोभिः अवयवैः सह सन्निकर्षो वर्तते, तर्हि प्रमा खलु भवेत्, किन्तु भ्रमः उत्पन्नः। सम्यक् वा? अवगन्तुं शक्यते न वा? सम्यक्। अनन्तरम् अन्यः एकः दोषः अत्र दृष्ट्वा वदन्तु। किं रूपं? रूपं किं? रूपं नैयायिकानां मते रूपमस्ति खलु, चक्षुर्मात्रग्राह्यो गुणः। किं रूपमस्ति अत्र? ब्रौन्, सत्यं खलु? इदं प्रमात्मकं ज्ञानं न वा? इदं किं रूपमिति पृच्छामि, दृष्ट्वा वदन्तु। ब्रौन् खलु, प्रमात्मकं ज्ञानमेव इदं।
किन्तु नैयायिकेन यः गुणः उक्तः सः नास्ति। अब रूपस्य अवयवाः एव न सन्ति, रूपस्य अवयवाः भवन्ति वा? तर्हि भूयोऽवयव इन्द्रियसन्निकर्षः अस्ति वा? तर्हि कथं? तर्हि इदं प्रमा एव न स्यात् खलु। भवदुक्तप्रकारेण प्रत्यक्षप्रमास्थले कः गुणः? भूयोऽवयव इन्द्रियसन्निकर्षः। किन्तु अस्ति वा? नास्ति। तथापि प्रमात्मकं ज्ञानम् उत्पन्नं खलु। इत्युक्ते भवता यः गुणः प्रत्यक्षप्रमाप्रयोजकत्वेन उक्तः सः गुणः अस्ति चेदपि पीतशङ्खः इति भ्रमः जायते, सः गुणः नास्ति चेदपि रूपविषयकं प्रत्यक्षज्ञानं जायते, प्रमात्मकं जायते। सम्यक्। किञ्च नैयायिकानां मते आत्मा अपि प्रत्यक्षः। आत्मा मनोरूपेण इन्द्रियेण गृह्यते। अहम् इति ज्ञानस्य आकारः अस्ति खलु। कः सन्निकर्षः? संयोगसन्निकर्षः। सम्यक्। किन्तु भूयोऽवयव इन्द्रियसन्निकर्षः अस्ति वा? आत्मनः अवयवाः एव न सन्ति। अवयवाः तु तस्यैव भवन्ति यस्य मध्यमपरिमाणं वर्तते। विभोः वा अणोः वा अवयवाः न भवन्ति। त्वन्मतरीत्या आत्मा विभुः निरवयवः। तर्हि तत्र भूयोऽवयव इन्द्रियसन्निकर्षो नास्ति, तथापि आत्मविषयकं मानसप्रत्यक्षं प्रमात्मकमेव। तर्हि उभयथापि व्यभिचारः अस्ति। यत्र एतादृशः गुणः अस्ति तत्रापि भ्रमात्मकं ज्ञानं जायते इति पीतशङ्खः इति उदाहरणम्। यत्र एतादृशः गुणो नास्ति तत्रापि प्रमात्मकं ज्ञानं जायते आत्मप्रत्यक्षे रूपादिप्रत्यक्षे च। इदम् उपपादयितुं शक्यते। सम्यक् अवगतं। किञ्च अनुमितौ किं कः गुणः? सल्लिङ्गकपरामर्शः। सम्यक्। तत्रापि दोषः अस्ति। कदाचित् असल्लिङ्गकपरामर्शेनापि उत्पद्यमानायाम् अनुमितौ प्रमात्वं भवति। एकम् उदाहरणं वदामि। पर्वतो वह्निमान् प्रमेयत्वात् अयम् अनुमानप्रयोगः समीचीनः हेतुः वा? पर्वतः वह्निमान् प्रमेयत्वात् समीचीनः हेतुः वा? कः दोषः अस्ति अत्र? अयं दोषः कः? प्रमेयत्वं सर्वत्र अस्ति इति दोषो वा? दोषः कः? किञ्चित् सम्यक् विचिन्त्य वदन्तु। नाम पदे दोषो जातः। अर्थः मया गृहीतः, भवन्तः किं वक्तुम् इच्छन्ति इति गृहीतं, किन्तु वाक्यप्रयोगः सम्यक् न कृतः। कुत्र हेतुरस्ति? साध्याभावे हेतुर्नास्ति भोः, साध्याभाववति हेतुरस्ति। साध्यं यत्र नास्ति तत्रापि हेतुरस्ति इति। साध्यं यत्र नास्ति तत्रापि हेतुरस्ति चेत् कः दोषः? तदेव कः दोषः इत्युक्ते कः हेत्वाभासः? श्वः पाठ्यते इति वा? व्यभिचारः। साध्यं यत्र नास्ति तत्र हेतुः वर्तते चेत् व्यभिचारो भवति। तर्हि प्रमेयत्वमिति दुष्टो हेतुः, असद्हेतुः। सम्यक्। तर्हि अनेन अनुमानेन कीदृशी अनुमितिः जायते? पर्वतो वह्निमान् इति अनुमितिर्जायते। सम्यक् वा? सम्यक् अस्ति। भाग्यवशात् पर्वते वह्निरपि अस्ति इति चिन्तयन्तु। पर्वते वह्निरपि अस्ति, न दृश्यते इति अन्यत्। अनेन महात्मना अनुमानं कृतं पर्वतो वह्निमान् प्रमेयत्वादिति। सम्यक्। सम्यक्। परामर्शः दुष्टः, असल्लिङ्गकपरामर्शः। अनुमितिरुत्पन्ना पर्वतो वह्निमान् इति। भाग्यवशात् पर्वते वह्निरपि अस्ति, तर्हि तज्ज्ञानं प्रमा वा भ्रमो वा? पर्वते वह्निः अस्ति वस्तुतः, अस्यापि ज्ञानं पर्वतो वह्निमान् इति। हेतुः दुष्टः भवतु, अनुमितिः कीदृशी? प्रमा खलु। तर्हि भवदुक्तः गुणो नास्ति, सल्लिङ्गकपरामर्शो नास्ति, तथापि प्रमात्मिका अनुमितिर्जायते। अवगतं वा? इदम् अवश्यं स्मर्तव्यम्। अद्वैतसिद्धौ शतवारमस्ति।
न्यायामृतकारैः अयम् अंशः न गृहीतः अस्ति यत् करणं दुष्टं चेदपि कदाचित् जायमानं ज्ञानं प्रमा भवितुमर्हति। इदानीं वेदान्तेभ्यः ब्रह्मनिश्चयो भवति। ब्रह्म तु सत्यं वर्तते, वेदान्तस्तु मिथ्या। मिथ्याभूतेन वेदेन कथं सत्यं ब्रह्म विषयीक्रियते इति वदन्ति। वेदः मिथ्या, तेन विषयीक्रियमाणं ब्रह्म सत्यं कुतो न भवति? भवितुमर्हति खलु? अवगम्यते वा? इदानीं प्रमालक्षणमस्ति चेत् जायमानं ज्ञानं प्रमा, तत् केन उत्पन्नं, कथम् उत्पन्नम् इति सर्वं किमर्थं चिन्तनीयम्? सम्यक् वा? इदानीम् असल्लिङ्गकपरामर्शेणापि जायमाना इयम् अनुमितिः प्रमा भवितुमर्हति, भवति खलु? तर्हि किं जातं? भवदुक्तः गुणो नास्ति, तथापि जायमानं ज्ञानं प्रमात्मकमेव अस्ति। अवगम्यते वा? तर्हि अधिकः कोऽपि गुणः नापेक्षितः। ज्ञानसामान्यसामग्री एव प्रामाण्यमपि प्रयोजयति। तदानीम् अस्माकम् उपरि एकः एव प्रश्नः, कदापि भ्रमो न स्यात्। यतोहि ज्ञानसामान्यसामग्री सर्वदापि अस्ति। प्रश्नः समीचीनः खलु? उत्तरं किमित्युक्ते दोषो न भवेत्। ज्ञानसामान्यसामग्री अस्ति, दोषोऽपि अस्ति चेत् भ्रमः। ज्ञानसामान्यसामग्री अस्ति, दोषो नास्ति चेत् प्रमा। सम्यक् वा? किन्तु कश्चित् क्लेशः अस्ति। किं जातं? ज्ञानसामान्यसामग्री पर्याप्ता, अधिकं किमपि नापेक्षितम् इति उक्तं खलु? किन्तु अधुना उक्तं दोषः न भवेत् इत्युक्ते दोषाभावः अपेक्षितः इति उच्यते। अधिकं गुणं नापेक्षते इति उक्त्वा इदानीं यदि अहं वदामि दोषाभावस्तु अपेक्षितः इत्युक्ते परतस्त्वम् आगतं खलु? ज्ञानसामान्यसामग्री, तत्र एवं वाक्यमस्ति भोः, प्रामाण्यस्य उत्पत्तौ स्वतस्त्वं वर्तते इत्यस्य वर्णनावसरे एवं वदन्ति, प्रामाण्यं ज्ञानसामान्यसामग्री प्रयोज्यं न तु अधिकं गुणम् अपेक्षते। तर्हि प्रश्नः, ननु एवं सति प्रमा किं भ्रमः अपि प्रमैव स्यात्? यतोहि प्रामाण्यस्य प्रयोजकं किं? ज्ञानसामान्यसामग्री, सा सर्वत्राप्यस्ति। कदापि भ्रमो न स्यात्। तदानीं वेदान्तिना उत्तरं वक्तव्यं, ज्ञानसामान्यसामग्री अस्ति, दोषोऽपि अस्ति चेत् भ्रमो भवति। तर्हि प्रामाण्यस्य प्रयोजकं किं? दोषाभावे सति ज्ञानसामान्यसामग्री इत्युक्ते अधिकं किञ्चित् स्वीकृतं खलु? अधिकं गुणं नापेक्षते इति किमर्थम् उक्तं तर्हि? अधिकं किमपि स्वीकृतं। सम्यक् वा? तत्र किमुत्तरम्? भोः, अधिकं किमपि न स्वीकृतम्। अधिकं स्वीकृतं वा? दोषः न भवेत् इति उक्तम्। तद् व्यवहारावसरे दोषाभावः भवेत् इति यद्यपि वदामः, किन्तु किमपि न स्वीकृतं। दोषो न भवेत् इति खलु उक्तं। दोषाभावः अपेक्षितः इत्युक्ते किमपि दोषाभावः इति कोऽपि पदार्थः अस्ति, सः अपेक्षितः इत्यर्थो वा? तत् केवलं नैयायिकानां शैली। दोषो नास्ति इति वक्तव्ये दोषाभावः अस्ति इति वदन्ति। किं भावपदार्थो वा? दोषाभावः इति कोऽपि मूर्तद्रव्यं वा तत्? नापेक्षितमित्येव अर्थः। दोषोऽपि नापेक्षितः इत्येव खलु अर्थः। अधिकं किं स्वीकृतम्? अधिकः गुणः इत्युक्ते भावपदार्थः कोऽपि स्वीकृतो वा? नैव स्वीकृतः। तर्हि क्लेशो नास्ति। सम्यक् अस्ति? अवगतं? विचारः समाप्तः। पङ्क्तिसमन्वयं कुर्मो वा? दिनत्रयानन्तरम् एकवारं परिभाषा पङ्क्तेः सन्निकर्षं कृत्वा पश्यामः वा? पुस्तकमस्ति वा? न आनीतं वा? भवन्तः कनिष्ठाः वा? लास्ट् बेञ्च्। भवन्तः कनिष्ठाः वा? अस्य इदम् उत्तरम्। के कनिष्ठाः? तद्वदन्तु। एते कनिष्ठाः। के सीनियर् मोस्ट्? सीनियर् मोस्ट्। तर्हि अवशिष्टाः नाम द्वौ एव, मध्यमौ द्वौ एव।
तर्हि इदानीं भवतां केषां नाम कनिष्ठानां परिभाषापाठः न जातो वा? इदानीम् आरभ्यते। तर्हि अहं यद् उक्तवान् तत् किमपि अवगतं वा? नाम अहं तु तर्कसङ्ग्रहात् खलु आरम्भं कृतवान्। तर्हि अवगन्तुं नाम मया साक्षात् किमपि वेदान्तः न उक्तः, तर्कसङ्ग्रहे एव आरम्भः कृतः अस्माभिः, वेदान्ते परिसमाप्तिः क्रियते। सम्यक् वा? तर्हि इदानीं केषां निकटे परिभाषापुस्तकम् अधुना अस्ति? द्वयोरेव निकटे वा? न अधुना अधुना आनीतं वा? नानीतं वा? इदं पश्यन्तु, अयं भागः अस्माभिः इदानीं समन्वयः कर्तव्यः अस्ति। विचारः मया उक्तः एव, यदि एते सर्वेपि विषयाः गृहीताः स्युः तर्हि पङ्क्तिसमन्वयः सारल्येन भवितुम् अर्हति। सङ्गतिम् एकं पुस्तकं पुरतः स्थापयतु, एकं पुस्तकं भवन्तः शेर् कुर्वन्तु। ये कनिष्ठाः सन्ति, प्रत्यक्षखण्डम् अधुना आरब्धवन्तः, ते किं कुर्युः? श्रद्धया शृणुयुः। आदौ सङ्गतिं वदामि। परिभाषायां 6 प्रमाणानि विस्तरेण निरूपितानि। 6ठं प्रमाणं निरूप्य अन्ते पुटद्वयं प्रामाण्यवादस्य निरूपणमस्ति। एवम् उक्तानां प्रमाणानां प्रामाण्यम् इति आरभ्यते वा? पङ्क्तिः पठनीया। एवम् उक्तानां प्रमाणानां प्रामाण्यं स्वत एव उत्पद्यते ज्ञायते च। सम्यक् वा? प्रतिज्ञावाक्यम्। एतावत्पर्यन्तं प्रमाणानि उक्तानि खलु, तेषां प्रामाण्यं स्वत एव उत्पद्यते ज्ञायते च। प्रमात्वम् इत्यर्थः। प्रमात्वं पूर्वं प्रमाणानि निरूपितानि, प्रमाः अपि निरूपिताः। सम्यक्? तर्हि अत्र प्रमाणपदस्य प्रमा इत्येव अर्थः। एवम् उक्तानां प्रमाणां प्रामाण्यं प्रमात्वं स्वतः एव उत्पद्यतेपि ज्ञायतेपि। इयं प्रतिज्ञा। नाम स्वतो ग्राह्यत्वं वर्तते, उत्पत्तौ अपि स्वतस्त्वं वर्तते, ग्रहे अपि स्वतस्त्वं वर्तते इति प्रतिज्ञा। अग्रे तथा हि इतः परं किञ्चित् वर्णनम्। आदौ प्रामाण्यं कीदृशं विवक्षितमिति वदन्ति। तथा हि स्मृत्यनुभवसाधारणम्। अनेन किम् अवगम्यते? आदौ प्रत्यक्षखण्डे आदौ स्मृतिसाधारणं प्रमात्वं स्मृतिव्यावृत्तं प्रमात्वम् इति उक्तं खलु। अत्र तु स्मृतिसाधारणं प्रमात्वं चिन्त्यते इति। इत्युक्ते अबाधितार्थविषयकज्ञानत्वं, विषये अनधिगतत्वं नास्ति। अबाधितार्थविषयकज्ञानत्वरूपं प्रामाण्यं चिन्त्यते। तदानीमेव तत् स्मृतिसाधारणं भवति। स्मृतिसाधारणं स्मृतिव्यावृत्तम् इति पदं तत्र अस्ति। तस्य कोऽर्थः इति ज्ञायते वा? स्मृतिसाधारणं प्रामाण्यं, स्मृतिव्यावृत्तं प्रामाण्यं। तत्सम्यक्। अहम् अस्य पदस्य अर्थं पृच्छामि। स्मृतिसाधारणं प्रमात्वं, स्मृतिव्यावृत्तं प्रमात्वम्, अनयोरर्थः ज्ञायते वा? न सम्यक्। किमस्ति? भवन्तः वाक्येन अर्थं वदन्ति, अहं तत् एक्साक्ट् पदं श्रोतुमिच्छामि। स्मृतिसाधारणम् इत्युक्ते स्मृतिवृत्ति, स्मृतिव्यावृत्तम् इत्युक्ते स्मृत्यवृत्ति इत्यर्थः। अवगतं वा? स्मृतिसाधारणं प्रमात्वम् इत्युक्ते स्मृतौ वर्तमानं प्रमात्वम्, स्मृतिव्यावृत्तं प्रमात्वम् इत्युक्ते स्मृतौ अवर्तमानं प्रमात्वम्। सम्यक्? स्मृतिवृत्तिप्रमात्वम्, अबाधितार्थविषयकज्ञानत्वम्। स्मृत्यवृत्तिप्रमात्वम्, अनधिगत अबाधितार्थविषयकज्ञानत्वम्। अवगतम्? अत्र कीदृशं प्रामाण्यं चर्चाविषयः? स्मृतिसाधारणम् इति तेन पदेन उक्तं। स्मृतिसाधारणम् संवादिप्रवृत्त्यनुकूलम्। इदं प्रामाण्यं कीदृशं? यस्मिन् इदं प्रामाण्यं वर्तते तज्ज्ञानम् अवश्यं संवादिनीं प्रवृत्तिं जनयति, सफलां प्रवृत्तिमेव तज्ज्ञानं जनयति। यस्मिन् ज्ञाने इदं प्रमात्वं वर्तते तज्ज्ञानं सफलां प्रवृत्तिं जनयति। संवादिप्रवृत्त्यनुकूलं भवति इदं प्रामाण्यं। सम्यक्? अग्रे
हाँ, इदं स्मरन्तु। अनधिगत अबाधितार्थ विषयक ज्ञानत्वं न चिन्त्यते। नैयायिकानां मते तद्वति तत्प्रकारक ज्ञानत्वं खलु तत् प्रामाण्यं चिन्त्यते। सम्यक्। तथा हि स्मृति साधारणं संवादि प्रवृत्त्यनुकूलं तद्वति तत्प्रकारकत्वरूपं प्रामाण्यं स्वत एव गृह्यते ज्ञायते च। सम्यक् अस्ति? अवगम्यते? अग्रे। इदम् उत्पत्तौ स्वतस्त्वं वर्तते इत्यस्य निरूपणम् आरब्धम्। सम्यक् वा? तच्च तादृशं प्रामाण्यञ्च ज्ञानसामान्यसामग्री प्रयोज्यं वर्तते। सम्यक्। न तु अधिकं गुणम् अपेक्षते। स्पष्टं? समन्वयो जातः खलु? समन्वये तात्पर्यं दिनत्रयं बहु उक्तम्, इदानीं पङ्क्तिसमन्वयो न भवति चेत् किम्? दिनत्रयं विस्तरेण यद् उक्तम्, इदानीं समन्वयः न भवति चेत् किं प्रयोजनम्? तच्च ज्ञानसामान्यसामग्री प्रयोज्यं न तु अधिकं गुणम् अपेक्षते। स्पष्टम्? अग्रे। तत्र इदं कारणं प्रमामात्रे अनुगतः गुणः कोऽपि न लभ्यते। नैयायिकेन प्रत्यक्षस्थले अन्यः गुणः उच्यते, अनुमितौ अन्यः गुणः, प्रमामात्रे अनुगतः गुणः तेन न उच्यते। सम्यक्। प्रमामात्रे अनुगतगुणाभावात्। गुणः इति अनुसन्धेयम्। प्रत्यक्षप्रमायां भूयोऽवयव इति अस्ति खलु? भूय इति वा? भूयोऽवयव इति नास्ति? अहं तदेव, नाम तत्र सन्धिकार्यं तथा अस्ति। भूयोऽवयव इन्द्रियसन्निकर्षः गुणः प्रत्यक्षप्रमायाम् इति नैयायिको वदति, तन्न इति अत्र उच्यते। नापि प्रत्यक्षप्रमायां भूयोऽवयव इन्द्रियसन्निकर्षः गुणः। कुतः? अग्रे अग्रे। रूपादिप्रत्यक्षे भूयोऽवयव इन्द्रियसन्निकर्षो नास्ति, किन्तु रूपप्रत्यक्षं प्रमा, आत्मप्रत्यक्षमपि प्रमा, भूयोऽवयव इन्द्रियसन्निकर्षो नास्ति। सम्यक्। अग्रे। सत्यपि तस्मिन् इति पठनीयम्। सत्यपि तस्मिन् भूयोऽवयव इन्द्रियसन्निकर्षो वर्तते चेदपि पीतशङ्खः इति तु भ्रमः इति अर्थः। स्पष्टम्? अग्रे। अतएव व्यभिचारस्य वक्ष्यमाणत्वादेव सल्लिङ्गकपरामर्शः इति कस्मिंश्चित् पुस्तके अस्ति वा? सल्लिङ्गकपरामर्शः चेत् स्पष्टप्रतिपत्तिर्भवति बहुव्रीहिसमासः इति। सत् लिङ्गं यस्मिन् परामर्शे सः परामर्शः सल्लिङ्गकपरामर्शः, सद्धेतुकपरामर्शः इति आशयः। अनुमितिप्रमायां सल्लिङ्गकपरामर्शः गुणः इत्यपि न। सम्यक्। कुतः? यत्र असल्लिङ्गकपरामर्शो वर्तते तत्रापि साध्यं पक्षे बाधितं नास्ति चेत् तज्ज्ञानं प्रमा एव भविष्यति। विषय अबाधेन इति स्यात् खलु? विषय साध्यस्य पक्षे साध्यं न बाधितं चेत् हेतुः कोऽपि भवतु, सद्धेतुर्वा भवतु असद्धेतुर्वा भवतु, साध्यं पक्षे वर्तते चेत् तत् प्रमा एव भविष्यति ज्ञानम्। विषयः बाधितः चेत् खलु बाधितार्थविषयकत्वात् भ्रमः, विषयः अबाधितः चेत् प्रमैव। हेतुः सन्वा भवतु असन्वा भवतु। सम्यक्। पुनः तां पङ्क्तिं पठन्तु। असल्लिङ्गपरामर्शादिस्थले अपि विषय अबाधेन स्पष्टं समन्वयो भवति। अग्रे। इदानीं कः क्लेशः इत्युक्ते अयं प्रश्नः मया पूर्वम् उक्तः। ज्ञानसामान्यसामग्री प्रयोज्यं प्रामाण्यं चेत् अप्रमा नैव स्यात्, अप्रमापि प्रमा स्यात् इति। भ्रमापि प्रमैव, नाम भ्रमः इति न स्यादेव। ज्ञानसामान्यसामग्री सर्वत्र तुल्या खलु, तर्हि प्रमैव सर्वं ज्ञानं प्रमैव स्यात्।
अप्रमा इति किमपि न स्यात्, अप्रमापि प्रमा स्यात्। कुतः? ज्ञानसामान्यसामग्री तत्रापि वर्तते इति कृत्वा। न चैवम् एवम् एवम् इत्युक्ते भवदुक्तप्रकारेण अङ्गीकारः क्रियते चेत् एवं यदि प्रामाण्यं ज्ञानसामान्यसामग्री प्रयोज्यं तर्हि अप्रमापि प्रमा स्यात् इति न। स्पष्टम्? अग्रे अयं हेतुः ज्ञानसामान्यसामग्र्याः अविशेषात्। कोऽर्थः? प्रमायामपि सा एव सामग्री वर्तते, भ्रमेपि सा एव सामग्री वर्तते, सामग्र्यां विशेषो नास्ति। प्रमास्थले अन्या सामग्री उच्यते, भ्रमस्थले अन्या सामग्री उच्यते चेत् सामग्र्यां विशेषो भवति, किन्तु भवता तथा न कृतं। ज्ञानसामान्यसामग्री इति उच्यते खलु, तर्हि सामग्र्यां कोऽपि विशेषो नास्ति, तर्हि अप्रमापि प्रमा स्यात्। सम्यक्? न चैवम् अप्रमापि प्रमा स्यात्। को हेतुः? ज्ञानसामान्यसामग्र्याः अविशेषात् इति न, इति खलु, इति न च वाच्यम्। दोषाभावस्यापि हेतुत्वम् अङ्गीक्रियते इत्युक्ते दोषाभावे सति ज्ञानसामान्यसामग्री प्रयोज्यं प्रामाण्यम् इति अङ्गीक्रियते। सम्यक्? तर्हि अप्रमापि प्रमा न भवति। इदानीं यत्र दोषः अस्ति तत्र अप्रमैव, यत्र दोषो नास्ति तत्र प्रमा। स्पष्टं? क्लेशो नास्ति? अग्रे परतस्त्वापत्तिः किमस्ति? न चैवं परतस्त्वम् इति वाच्यं। भोः, अधिकं गुणं नापेक्षते चेत् स्वतस्त्वं, दोषाभावः अपेक्षितः चेत् परतस्त्वं खलु। प्रश्नः अवगतः? दोषाभावः अपेक्षितः चेत् परतस्त्वं खलु इति न च वाच्यम्। कुतः? परतस्त्वात्। आगन्तुकं किञ्चित् भावकारणम् अस्ति चेदेव परतस्त्वं। भोः, आगन्तुकम् इत्युक्ते आगन्तुकम् इदं पदम् आगतमस्ति परिभाषायाम् अनिर्वचनीय रजतोत्पत्ति प्रकरणे। आगन्तुको दोषः इति आगतं खलु। आगन्तुकः तदेव। आगन्तुकः इत्युक्ते जन्यः दोषः। अविद्या इति दोषः अनादिः दोषः। आगन्तुकः दोषः इत्युक्ते जन्यः दोषः, उत्पद्यमानः, उत्पत्तिविनाशशाली आगन्तुकः, उत्पत्तिविनाशशाली आगन्तुकः इति उच्यते। तर्हि आगन्तुकं भावकारणम् अङ्गीक्रियते चेदेव परतस्त्वम्। अवगतं वा? अग्रे तर्हि उत्पत्तिविचारः समाप्तः। ज्ञायते च प्रामाण्यं स्वतः इति ज्ञप्तौ परतस्त्वम्। इदम् अन्यः प्रयोगः। ज्ञप्तौ परतस्त्वम्, उत्पत्तौ परतस्त्वम् इति। ज्ञायते च प्रामाण्यं स्वतः। अग्रे स्वतो ग्राह्यत्वं नाम किम् इति वदन्ति। इदं स्पष्टम्, इदम् उक्तमेव अस्ति। अग्रे इदानीं स्वकीया प्रक्रिया। स्वम् इत्युक्ते प्रामाण्यं, स्वाश्रयः वृत्तिज्ञानं, तद्ग्राहकं साक्षिज्ञानं, तेन साक्षिणा वृत्तिज्ञाने गृह्यमाणे तन्निष्ठं प्रामाण्यमपि गृह्यते इति खलु पङ्क्तिः। सम्यक्? अग्रे अयं तस्य प्रश्नः। वो प्रामाण्यं स्वतः एव ज्ञायते चेत् प्रामाण्यसंशयो न स्यात्, प्रामाण्यसंशयः न उपपद्येत इति न च। कुतः? अयमर्थः दोषः अस्ति चेत् प्रामाण्यं न गृह्यते। तर्हि प्रामाण्यं स्वतः ज्ञायते इत्यस्य कोऽर्थः? दोषाभावः अस्ति चेत् यावज्ञानग्राहकसामग्री ग्राह्यं भवति इत्येतावानेव आशयः। इदानीं मया सर्वांशेन पङ्क्त्यर्थः न उक्तः, किन्तु भवद्भिः अवगन्तुं शक्यते। अनन्तरं समन्वयं कुर्वन्तु। अग्रे यद्वा इत्युक्ते प्रकारान्तरम्। एतावता किमुक्तं? दोषाभावे सति यावज्ञानग्राहकसामग्री ग्राह्यत्वं ज्ञप्तौ स्वतस्त्वम्, अथवा यावज्ञानग्राहकसामग्री ग्राह्यत्व योग्यत्वं। तर्हि क्लेशः एव नास्ति। योग्यत्वमस्ति, न गृहीतं तदन्यत्।
योग्यता सत्त्वेऽपि। सम्यक् अवगतं वा? यत्र प्रामाण्यं न गृहीतं तत्र दोषः अस्ति इति कृत्वा न गृहीतं। तावता प्रामाण्यस्य स्वतोग्राह्यत्व योग्यत्वं नास्ति इति न, योग्यता वर्तते, दोषः अस्ति इति कृत्वा न गृहीतं। सम्यक्, अतः संशयो भवति। इदं प्रामाण्यवादः समाप्तः। इतः परम् अप्रामाण्यं तु परतः एव गृह्यते, परतः एव उत्पद्यते इति विचारः, तत् अनन्तरं द्रष्टुं शक्यते। यदविद्याविलासेन भूतभौतिकसृष्टयः तन्नौमि परमात्मानं सच्चिदानन्दविग्रहम्।